बुद्धे राम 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 श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंदा गोविंदा जय जानिकांत स्मरण जय जय राम राम हर हर नम पार्वती पदे हर हर महादेव सिद्धि विनायक स्वामी की जय आंजनेय स्वामी की जय सद्गुरु महाराज की जय सगल साधु मल्ल की जय அதாவது நம்ம ஏற்கனவே ஸ்ரீமத் பாகவதத்தில் 11வது அத்தியாயத்தோடு பூர்த்தி பண்ணிருக்கோம். முதல் ஸ்கந்தம் 11வது அத்தியாயத்தோடு பூர்த்தி பண்ணியிருக்கோம். இப்போ 12வது அத்தியாயம் ஸ்ரீமத் பாகவதத்தில் பார்க்கலாம். துவாரகா பிரவேசத்தோடு பூர்த்தி பண்ணியிருக்கோம் கிருஷ்ண பரமாத்மா. இப்போ 12வது ஸ்கந்தம் முதல் ஸ்கந்தம் 12வது அத்தியாயம் பார்க்கலாம். அது துவாதசாத்தியாய சௌனகுவாச்ச அஸ்வத்தாம்ன உபசிருஷ்டேன பிரம்மசிஷ்ணோர் தேஜசா शौणुवाच अश्वत्थाम्न उपसृष्टेन ब्रह्मशिष्णोर्तेजसा उत्तराय हदो गर्भ ईशेन अजीवित पुनः दास्य जन्म महाबुद्धेः कर्माणि च महात्मनः निधनं च यदैवासीत् स प्रयत्य गतवान् यथा तदिदं शोधमिच्छामो वदिदं यदि मन्यसे ब्रूहि न सत्तदानानं यस्य ज्ञानम् अताच्युकः सुदोवाच अभिवदत् धर्मराजः पितृवत् रञ्जयन् प्रजाः निःस्पृहः सर्वगामिभ्यः कृष्णपादाब्जसेवया संवदक्रदवो लोकः महिषी भ्रातुरमहि जम्बुद्वीपाधिपत्यं च यशश्च त्रिदिवं कथं किं दे काम सरस्पार्ह मुगन्तमनसोत्विजाः आदिचक्रुर्मुदं राज्ञः श्रुतिदस्यं यथेतरे माधुर्गर्भकदो वीरः स तथा मृगनन्दन ततश्च वरुषं कश्चित् दह्यमान् अस्ततेजसा अङ्गुष्ठमात्रम् अमलं स्फुरत् पुरडमौलिनम् अभिच्छेदर्शनं श्यामं धरित्वासदमच्युतं श्रीमत्तीर्घचतुर्बाहं तप्तकाञ्चनकुण्डलं शतचक्षं गदापाणिम् आत्मनः सर्वदोदिशं परिभ्रमन्तम् उल्कापां भ्रामयन्तं गदामुहुः हस्ततेजस्वगतया निहारमिव गोपतिः वेदमन्तं सन्निकर्षे पर्यक्षदक्क यत्यसौ विदुह्य तथामेयात्मा भगवान् धर्मकुप्पविभुः विशदो दशमासस्य तत्रैव अन्तर्तते हरिः तद सर्वगुणोतर्के सानुकूलग्रहोदये जज्ञे वंशधर पाण्डुः भूयः पाण्डुरिवौजसा अस्य प्रेतमना राजा विप्रैदौम्यकृपादिभिः जातकं कारयामास भाषयित्वच्च मङ्गलम् हिरण्यं मह्यं ग्रामान् हस्त्यस्मान् नृपतिर्वरान् प्रातस्फन्नं च विप्रेभ्यः प्रजातिथ्यस्य तीर्थवित् तमोच ब्राह्मणस्तुष्टा राजानं प्रशयान्विदं येष ह्यस्मिन् प्रजातन्तौ पूर्णं पौर्वर्षव दैवेन अप्रतिघातेन शुक्लः संस्थामुपेयुषि राधो वो अनुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान् नाम्ना विष्णुराध इति लोके बृहत्सवाः भविष्यति न सन्देहो महाबाहवदो महान् दृष्टुवाच अप्येष वंश्यान् राजऋषीन् दृष्टुवाच अप्येष वंश्यान् राजऋषीन् पुण्यश्लोकान् महात्मनः अनुवर्तितस्त्वित्य साधुवादेन भक्तमः ब्राह्मणवचुः पार्थ प्रजापिता साक्षात् इक्ष्वाकुरिपमाणवः ब्रह्मण्य सत्यसन्धश्च रामो दार्शनिर्यदा येष दाता शरण्यश्च यदा कौशीनरशिभिः यशो विधनिता स्वानं दौशन्तरीप यज्वनां दण्डिनाम् अक्रणीर्येष तुल्यश्च अर्जुनयोत्वयोः उदास इव दुर्दशः समुद्रैव दुस्तरः मृगेन्द्रैव विक्रान्तो निषेव्य हिमवाणिव यदुक्षरवसुदेव वासु सहिष्णुपितराभिव पितामहः समसाम्ये प्रसादिगिरिशोपमः आश्रय सर्वभूतानं यदा देव रमाश्रयः सर्वसद्गुणम् आहात्म्ये येष कृष्णम् अनुव्रतः तन्तिदेव इवोदारो ययादिरिवधार्मिकः तृतीयबलिसमः कृष्णे प्रह्लाद इव सत्करः आहर्तैषो अस्मवेदानां वृत्तानां पर्युपासकः राजऋषीणां जनयिता शास्त्राच उत्पदकामिनां निग्रहीता कलिर्येष भुवो धर्मस्य कारणात् दक्षगात् आत्मनो मृत्युं तजोपुत्रोपसर्जितात् प्रवत्स्यत उपसृत्य मुक्तसङ्गपदं हरेः जिज्ञासित आत्मा यातात्म्यो मुनिर्व्यास सुधादसौ यद्वेदं तवगङ्गायां यास्यत् अत्ताकुतोभयम् इदरज्ञ उपादिश्य विप्रः जातककोविदः लब्धापचर्यः सर्वे प्रतिजग्मुः स्महान्मग्रहान् स एष लोके विख्यातः परीक्षितिः यत्प्रभुः गर्भे दृष्टमनित्यायन् परीक्षेत नरेष्टिः स राजपुत्रो पवृते आसो शुक्ल इवोडुपः आवर्यमाण पितृभिः काष्ठावीर्यव स्वान्वहं यक्षमाण अस्ममेदन ज्ञातिद्रोहो जिहासया राजलप्ततनो तद्यौ अन्यत्र करदण्डयोः तत् अभिप्रेतमालक्ष्य भ्रातरो अच्युतचोदितः धनं प्रहीनम् आचक्रुर् उदीच्यां दिशि भूरिशः देन सम्प्रति संभारो
धर्मपुत्र युधिष्ठिरः वाजमेजस्त्रिभिर्वेदो यज्ञ समयजत हरिम आहुद भगवान् यारिपद्गजेन्द्रपम उपासकदिचिन्मासान सुहृदं प्रियकाम्यया अधोराज्ञा प्राणुज्ञातः कृष्णाय सह बन्धुभिः ये द्वारपदिं ब्रह्मण सार्जुनो यदिर्वृतः इति श्रीमद्भागवते महापुराणे परमहंस संहितायां प्रथमस्कन्धे नैमिषोपाख्याने परिषद जन्मादि उत्कर्ष नाम द्वादश अध्यायः। श्री हरे नमः श्री हरे नमः श्री हरे नमः। गोपिका जीवन स्मरण गोविंद गोविंद। जय जानिकांत स्मरण जय जय राम राम। मंचिने स्वामी की जय। अथ त्रयोदश अध्यायः। सुदोवाच विदुरस्ते त्रयात्रायां मैत्रेयदात्मनो गतिं यात्वा गातास्तिनपुरं दयावाप्त विवित्सितः यावद कृतपत्रष्टान सत्ता कौशारवक्रतः जातिक भक्तिर्गोविन्ते तेभ्यश्चौबररामः तं पन्तमासतं दृष्ट्वा धर्मपुत्रः सखानुजः धृतराष्ट्रो योत्सश्च सोदः सारत्वतप्रदा गान्धारी द्रौपदी ब्राह्मण सुभद्रा चोत्तरकृपि अन्यश्च जामय पाण्डुर्न्यादय ससुतास्त्रियः प्रत्युजग्मुं प्रहर्षेण प्राणं तन्वयिवागतम् अभिसंगम्य विधिवत् परिष्वंग अभिवादनैः मूच प्रेम पुष्पकं विरहोत्कण्ठ्यगातराः राजा तमहयान चक्रे कृतासन परिग्रहं तम वक्तवन्तं विश्रान्तं आसीनं सुखमासने प्रश्रया वणदो राजा प्राह देशं च शृण्वताम् युधिष्ठिरोवाच अविस्मरदनो युष्मत् पक्षच्छाया समेदितान् विवद्गणान् त्रिशात्म्यादिर्मोचिता यत्समातृकाः कया वृत्तावर्तितं वश्चरद्भिः क्षितिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेविदानि ह्य भूतले भवत्पिता बाहवदाः तीर्थभूता स्वयं विभो तीर्थि कुर्वन्ति तीर्थानि स्वान्तस्तेन गदाप्रदा अविनः सुहृदस्ताद बान्धवा कृष्णदेवताः पृष्टा श्रुता वा यतपः स्वबुद्ध्यां सुगमासते इत्युक्तो धर्मराजेन सर्वं तत् समवर्तयत् यदा न बोधं क्रमशो विना यदुकुलक्षयं नन्वप्रियं दर्भषकं दृढां स्वयम् उपस्थितं न वेदयत् सकर्णो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालम् अदा वात्सित् सत्कृत देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अभिप्रद अद्यमा दण्डम यदावत् अककारिषु यावत् तदारसुत्रत्वं सावत् वर्षशतं यमः युधिष्ठिरो लप्तराज्यो दृष्ट्वा पौत्रं पुरन्दरं भ्रातुभिर्लोहपालाभैः मुदे परयाश्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अन्यक्रामत्तभिज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रम् अभाषत राजन् निर्गम्यतां शीघ्रं पश्येदं भयमाहदं प्रतिक्रिया न यस्यः कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषां न समागतः येन चैव अभिवन्नो अयं प्राणः प्रियतमैरवि जनसत्यभियुज्येत किमुदान्ये धनादिभिः पितृप्रातृसुहृद्पुत्रः हतास्ते विगतं वयः आत्मा च चरयाग्रस्तः परगेकम् उपाससे अहो महीयसी जन्तोः जीविदाशा यया भवान् भीमा अपवर्जितं पिण्डम् आदत्ते गृहपालवत् अग्निना सृष्टय ततश्च गरो धाराश्च दूषितः हृदं क्षेत्रं धनं येषां तत्तत्ते असुभिः क्रियते तस्याविधवदेहोऽयं कृपणस्य जिजीविषोः परिधि अनिच्छतो जीर्णो जरया वाससीव कदस्वात्तमिमं देहं विरक्तो मुक्तबन्धनः अभिज्ञातगतिर्जह्यात् सभेधीर उदाहृतः यस्वगात् फलतो वेह जातनिर्वेद आत्मवान् यदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अदोदीचिम दिशं जातो स्वैरज्ञात गतिर्भवान् इदो अर्वाक् प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेण अनुजेन प्रज्ञाचक्षुबोधित आजमीडः चत्वा स्वेष स्नेहपाशान् दृढिम्नो यश्चक्राम प्राप्त संदर्शितात्वा पदिं प्रयान्तं सबलस्य पुत्री पदिव्रता चाणु जगाम सात्वी हिमालयोनस्त दंड प्रहर्ष महनस्मिनामिव सत्संप्रहारः आजाद शत्रु कृतमैत्रो हुदाग्निः विप्रन्नत्वा तिलको भूमि रुक्मिः मुखं प्रविष्टो उर्वन्तनाय न चावस्यत् पितरौ स्वबलिं च तत्र सञ्जयमासीनं तत्प्रचत् विक्तमानसः गावल्कणिक्वग्नस्तादो वृत्तिहीनश्च नेत्रयोः अम्ब च हतपुत्रात्त पितृव्यक्वगद सुहृत् अभिमय्य कृतप्रज्ञे हतवन्तः भार्यया आसं समान समलम गंगायां दुःखितापतत् पितृव्युपरदे पाण्डौ सर्वान्न सुहृतशिशून् हरक्षतां व्यसनतः पितृव्यक्वगदापितः सोदोवाच कृपया स्नेहवैक्लव्यात् सोद विरहकर्षितः आत्मस्वरम् अचक्षाणो न प्रत्याह अधिपीडितः
विमृजाश्रुनि पाणिभ्यां विष्टप्यात्मनमात्मना अजातशत्रुं प्रत्युचे भ्रवोः पादौ अनुस्मरन् संजीवाच नाह वेद व्यवसितम पितृभः कुलदन्तन कान्दार्या वा महाबाहो मुषितो अस्मि महात्मभिः अदा जगाम भगवान् नारदः स्वतुम्बुरुः प्रत्युत्थाय अभिवात्याः सानुजो अप्यर्चयन्निव इति श्रुवाच नाहं वेद कदिं पित्रोः भगवन् क्व कदापितः हम बापा हतपुत्रार्थ क्व कदाच तपस्विनी कर्णधार इवा बारे भगवान् पारदर्शकः अदा बभाषे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचोराचन यदीश्वर वशं जगत् लोकः सबाला यस्येमहे वहन्ति बलिमीषिदुः स्वसंयुनक्ति बोधाने सयेप वियुनक्ति च यदा खावो नशिप्रोदाः तन्त्यां बत्तः स्वतामभिः वाक्तन्त्यां नामविर्बत्तः वहन्ति बलिमीषिदुः यदा क्रीडोपस्कराणां संयोगपिकमाभिः इच्छया क्रीडुः स्यादौ तदीप ईशेच्छया दृढां यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयं सर्वदन्न हि शोच्यास्ते स्नेहदन्यत्र मोहजात् तस्मज्जह्यङ्कवैक्लव्यम् अज्ञानकृतमात्मनः कदम तणाद कृपण वर्तेरंस्तच्च मां विना कालघर्म गुणाधीनो देहोऽयं पाञ्चभौतिकः कदमन्यस्तुगो भयत् सद्भग्रस्तो यदा परम अहस्तानि सहस्तानम् आपतानि चतुष्पदां फाल्गुनि तत्र महदां जीवो जीवस्य जीवनं तदिदं भगवान् राजन्येक आत्मनां सदृक् अन्तरो बाधे पश्य तमायुयोरदा सोऽयं मत्य महाराजः भगवान् बोधपावनः कालरूप अवतीर्णो अस्याम् अपावाय स्वरत्पुषां निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्योऽयम् अपेक्षत्वं भवेत् यावदेश्वरः धृतराष्ट्र सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवद ऋषीणाम् आश्रमं गतः शोधभिः शब्दभिर्या वै स्वर्तुनि शब्दता व्यदात् शब्दानां प्रीतिः शब्दस्रोतः प्रचक्षते स्नात्पाणसमणं तस्मिन् हुत्वा चाक्निन् यथाविधिः अपक्ष उपशान्तात्मस आस्ते विगदैशनः यदा सनोजितस्वसः प्रत्याहृद षडीन्द्रियः हरिपापणया त्वस्त रजसत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञ प्रविलाप्यन्तं ब्रह्मण्यात्मानमादरेः घटाम्बरं विवाम्बरे तस्तमाय गुणो दुर्को निरुद्धकर्णाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः अस्यान्तरायो मयिवाभो संन्यस्त अखिल कर्मणः सवा अद्यतनात् राजन्न परदः पंचमे अहनि कलेवरं हास्यति स्वं तस्य भस्मी भविष्यति दह्यमाण अग्निविर्देहे पत्युः पत्नी सहोडजे बहिस्थितः पतिं सात्वे तमग्निमनुपेक्ष्यति विदुरस्तु तदाश्चर्यं निशाम्य उल्लन्तन हर्षशोकयुधस्तस्मात् गन्धतीर्थनिषेपकः एतत्त्वा अदारुहत् स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि गत्वा अजहाच्युचः श्री हरे नमः श्री हरे नमः श्री हरे नमः जीवनस्मरण गोविंद गोविंद अथ चतुर्दशाध्यायः सुदुवाच संप्रस्थिते द्वारकायां जिष्णुबन्धुतदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विशेषितं यदिदा कतिचिन्मासाः तदा नायात् ततो अर्जुनः तदर्शगौररूपाणि निमित्तानि कुरुत्वः आलस्य च गतिं रौद्रां विवर्यस्तत्तुधर्मिणः पापयसिं नृणां वार्तां क्रोधलोभान्तर्दात्मनां जग्मप्रायं व्यवहृतं शाट्यमिश्रं च सौहृदं पितृमातृसुहृत्प्रातृ दम्पतीनां च कल्कनं निमित्तान् अत्यरिष्टानि काले त्वनुगते नृणां प्लवत्यधर्मप्रकृतिं दृष्ट्वा वाचानुजं नृपः युधिष्ठिरोवाच सम्प्रेषितद्वारकायां जिष्णुर्बन्धुततृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विशेषितं कदा शब्दाधुनामास भीमसेन दबाणुजः नायादि कस्य वा हेतुः नाहं वेदितमञ्जसा अभिदेवर्षिणा आदिष्टः स कालो अयम् उपस्थितः यदा आत्मनो अङ्गमाक्रीडं भगवान् उत्सुक्षति यस्मान्न सम्बुधराजं दाराभ्राणाकुलं प्रजाः आसन् सपत्नविजयो लोकंश्च यदनुग्रहात् पश्यत्पादान् नरव्याकृ दिव्यान् बहुमान सदैहिकान् दारुणान् संसदो अधुरात् भयं नो बुद्धिमोहनं पूर्वक्षबाहवो मह्यमस्फुरन्त्यङ्ग पुनः पुनः वेपदश्चापि हृदये आराधास्यन्ति विप्रियं शिवैषोत्यन्तम् आदित्यम् अभि रौत्यनलारणाम् ओमङ्गसारमेयो अयम् अभिरेपत्य
इत्यभिरुवत् हस्त कुर्वन्ति मां सव्यं सव्यं दक्षिणं पशुपापरे पाकं च पुरुषव्या प्रलक्षये द्रुतो मम मृत्युदो खबोदाय मूलकः कम्पयन् मनः प्रत्युलकश्च गुह्वाणैर् अनित्रौ शून्यमिच्छतः धूम्रादिश परितयः कम्बते बहु सहस्रभिः निर्गातश्च महांस्ताद सागं च स्तनयित्नुभिः वायुर्वादि करस्पर्शो राजसा वशिजं स्तमः अशुक वसन्ति जलदः बीभत्समिव सर्वतः सूर्यं हतप्रभं पश्य ग्रहमत्तं विदो दिवि स्वसङ्कुलैर्बोधखणज्वलिते इव रोदसी अत्युन्नतश्च ऋषिभिदः सरांसिच्च मनांसिच्च न ज्वलत्यग्निराज्यनः कालो अयं किं विधास्यति न पिबन्ति स्तनं वत्स न दुह्यन्ति च मातरः वदन्ति अश्रुमुखा गावो न कृष्यन्ति वृषभा व्रजे दैवदानि रुदन्ति व स्थित्यन्ति शुच्चलन्ति च इमे जनपदा ग्राम पुरोद्यानखराश्रमः भ्रष्टश्रयो निरानन्तः किमकं दर्शयन्ति नः मन्ये एतर्महोत्पादे नूनं भगवतपतिः अनन्यपुरुषश्रीभिः हीन भूर्हदसौभगाः यदि चिन्तयदस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमत् ब्रह्मण यदुपर्यः कवित्वचः तं पादयो निबदितं यदा पूर्वमातुरम् अधो वदनम् अभ्यन्तुं सुजन्तं नयनाब्जयोः विलोक्योत्त विघ्नहृदयो विच्छायामनुजं नृपः पृच्छति स्म सुहृन्मध्ये संस्मरन् नारदेरिदम् विदुषुवाच कश्चित् आनत्तपुर्यां नः स्वजना सुखमासदे मधुभोजत असत्कारक सात्वतान्तक कृष्णयः सूरमादामः कश्चित् स्वस्त्यास्ते वादमार्षः माधुरसाणुज कश्चित् कुशल्याणकतन्तुभिः शब्दस्वसार तत्पत्न्यः माधुलान्यः सखात्मजः आसीदे सष्णुषा क्षेमं देवैः प्रमुखः स्वयं कच्चित् राजा आहुको राज्यवत्य असद्पुत्रो अस्य चाणुजः हृदिकससुदो अक्रूरो जयन्तगदसारणाः आसदे कुशलं कश्चित्ये च शत्रुजितादयः कश्चिदात्य सुगं स राम भगवान् सत्पदं प्रभुः सत्यं न सर्वपृष्ठेनां सुगमास्ते महारथः गम्भीररयो अनिरुद्धो वर्तते भगवानुद सुषेणश्चारुदेष्णश्च साम्बो जाम्बोपति सुतः अन्यश्च काष्ठप्रवरः सपुत्र दृषभातयः तदेवाणुचरः सौरः शुद्धदेव उत्तवादयः सुरन्तनन्तशिष्यन्या ये चान्ये सात्वदर्शवः अभिस्वस्त्यासते सर्वे रामकृष्णापूजाश्रयाः अविस्मरन्ति कुशलम् अस्माकं बद्धसौहृदः भगवान् अपि गोविन्द ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां सुखमास्ते सुहृत्प्रदः मङ्गलाय च लोहनम क्षेमाय च भवाय च अस्ति यदुकुलापोदौ आद्यो अनन्तसगः पुमान् यद्बाहुदण्डगुप्तायां स्वपुर्यां यदवो अर्चिताः क्रीडन्ति परमानन्तं महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादियो त्वयष्टसहस्रयोषितः यजत् सङ्ख्ये त्रिदशंस्तथा शिशोः हरन्ति वज्रायुध वल्लभोचिताः यद्बाहुदण्डाप्युतयाणजीविनो यदुप्रवीरां शहुदोपया बहुः अधिक्रमन्त्याङ्घ्रिभिराहृदाम बलात् सभां सुधर्मं सुरसत्तमोचिताम् कच्चित्तनामयं ताद भ्रष्टतेजा विभासि मे अळुत्तमाण अवज्ञातः किं वा ताद चिरोषितः कश्चिन्नाभिहतो अपापिः शब्दादिभिरमङ्गलैः न तत्तमुक्तमत्तिभ्यः आशया यत्प्रतिश्रुतं कश्चित् ब्राह्मणं बालं गाम्वृत्तं लोहिनं स्त्रियं शरणवस्तुतं सत्वं नात्यक्षिः शरणप्रदः कश्चित् नाहमहंव्यां ग्राम्यां वा सत्कृतां स्त्रियं पराजितवाद भवन्नोत्तमैर्नासमैः पदी अभिस्थित्यपर्यपुङ्कास्त्वं सम्भोज्यान् वृत्तबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान्न यतक्षमं कश्चित् प्रेष्ठतमेनाद हृदयेन आत्मबन्धुना शून्यस्मि रहितो नित्यं अन्यसे दे अन्यथा न रुक् श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ पंचदशोऽध्यायः सुदुवाच இப்போ அர்ஜுனுடைய புலம்பல் இதுல மகாபாரத சாரம் அடங்கியிருக்கு அப்படின்னு பார்க்கலாம். அது பஞ்சதசோத்தியாய சுதவாச்ச ஏவம் கிருஷ்ணசக कृष्णो भ्रात्रा राज्ञा आविकल्पितः नानासङ्गास्पदं रूपं कृष्णविश्लेषकर्षितः सुखे शोकेन सुष्यत्पतन् हृत्सरोजो हतप्रभः विभुं तमेव अनुध्यायन् अशक्नोत् प्रतिभाषितं हृच्छण संस्थप्य स्वच पाणिना अमृज्य नेत्रयोः परोक्षेण समुन्नत
प्रणय औत्कण्ठ्य गातराः सख्य मैत्रं सौहृदं च सारथ्यादृश संस्मरन् नृपम् अकर्षमित्याह बाष्पगतकथया गिरा अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे अपहृतं तेजो देव विस्मापनं महत्। यस्य क्षणवियोगेन लोहो हि अप्रियदर्शनः उक्तेन रहितो ह्येषमृतकः पृच्छते यदा यत्संशया द्रुपदकेकमुपागतानां राज्ञां स्वयं वरमुखे स्मरदुर्मदानां तेजो हृदं खलु मया विहतश्च मत्स्यः सञ्जीकृतेन धनुषादिगता च कृष्ण यत्सन्निधावहमु गाण्डवाग्नये अदामिन्द्रं च अमरगणं तरसा विजित्य क्लप्ता सभामयकृतात्पुत यत्सन्निधावहमु गाण्डवाग्नये अदामिन्द्रं च सामरगणं तरसा विचित्य दत्ता सभामयकृतात्पुत शिल्पमाय जिज्ञाहरन् नृपतयो बलिमत्परेदे यद्देजसनृपशिरो अङ्घ्रि महान् महार्ते आजानुजस्तव गतायुध सत्त्ववीर्यः तेन हृद प्रमदनाद महाय भूप यन्मोचितस्ततनयन् बलिमत्परेदे पत्न्यस्तवा अधिमख क्लुप्त महाभिषेक श्लाघिष्ट चारु खबरं किरभिः सभायां सृष्टं विहिरी पदयोः पतिताश्रुमुख्या यस्तस्त्रियो अकृतः हदेश विमुक्तकेशाः यस्तत् स्त्रियो अकृत हदेश विमुक्तकेशः यो नो जुगोपवनमेत्य दुरन्तकृच्छात् दुर्वासुस हरिरचितात् आयुधाक्रबुक्यः साहानशिष्टम् उपयुज्य यदस्त्रिलोकिं तृप्तमंस्त सरले बनिमग्नसङ्गः यद्देशसात भगवान् युधिशोलपाणि दृष्माविदः सकिरिजो अस्त्रमदान्निजं मे अन्येऽपि चाहममनैव कलेबरेण प्राप्तो महेन्द्र पवने महदासनात्तम् तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणमरादिवदाय देवाः सेन्द्राश्रिता यदनुपाविदमाजवीरदेनाहमत्यमुषितः पुरुषेण पुम्ना यद्बान्धवकुल गुरुबलाप्तिमा अनन्तभारम् एकोरदिन ततरे अहमदार्य सत्वम् प्रत्याहृदं बहुदलं च मया परेशं तेजस्पदं मणिमयं च हृदं शिरोभ्यः यो भीष्मकर्ण गुरुशल्य चमुष्पदप्र राजन्यवर्ज्य रथमण्डलमण्डितासु अक्वेचरमपि बहु रथयोधबाणाम् रथयोधबाणम् आयुर्मणं सुच्यदृशा सह ओजहार्चत् यद्दोषमा प्रणिहितं पूर्वभीष्मकर्ण नप्तृत्रिहत्त शरसैन्दव बाह्लिकात्यैः अस्त्र नमोघमहिमानि निरूपितानि नो बस्पशुर्जु हरिदासं विवासुराणि सौत्यव्रतः कुमुदिना आत्मत ईश्वरो मे यत्पादपद्मम् अपवाय भजन्ति भव्याः मां शान्तवाहमर्यो अदिनो भविष्टं न प्राहरन् यदनुभावनिरस्तचित्तः धर्मनिधरुचिरस्मित शोभितानि हे पार्थ हे अर्जुन सखे गुरुनन्तनेदि संजल्पितानि हृदय स्पृशानि स्मर्तुलुडन्ति हृदय मम मातपस्य सय्यासनाडन विकत्तन भोजनादिषु ऐक्यात्मयस्य हृदवाणीति प्रलप्तः सख्यु सखे पितृवद्दनयस्य सर्वं सेहे महान् महितया कुमुदेरहं मे सोऽहं ध्रुवेन्द्र रहित पुरुषोत्तमेन सख्य प्रियेण सुहृदा हृदयेन शून्यः आत्मञ्जुरुक्रम परिक्रम अंगम रक्षन् ओभिरसद्भिरबलेवन् विरज्युतोऽस्मि तत्त्वैधनस्त यशव सरदो हयास्ते सोऽहं रदि नृपतयो यद आणमन्ति सर्वं क्षणेन तद्दभूत् असदीश रिक्तं भस्मन् हुदं कुहकरात्तम् इवोक्तमूष्यां राजस्तया अभिपृष्टानं सुहृतं न सुहृत्परे विप्रसाम विभूडानं निक्तदा मुष्टिभिर्मितः वारण मधुरां विद्वा मधुर्मध्यत चेतसाम् अजानताम् इवो अन्योन्यं चतु पञ्चावशेषिताः प्रायेण इदत्तु भगवत ईश्वरस्य विशेषितं विदो निक्तन्ति भूतानि हि भावयन्ति च यन्मितः जलोकसां जले यत्पन्न महान्तो अदन्त्यनीयसः दुर्बलान् बलिनो राजन् महान्तो बलिनो मुतः एवं बलिष्ठ यदुभिः महद्भिरितरान् विभुः यदिभिरन्योन्यं भूभारण संजहारः देशकालत्वयुक्तानि हि हृत्ताभोपशमानि च हरन्ति समस्मरत चित्तं गोविन्दाभिहितानि मे सुदवाच एवं चिन्तयतो विष्णोः कृष्णपाद सरोरुहं सौहर्तेन अधिकारेण शान्ता आसीत् विमलामतिः वासुदेवाङ्घ्रि अनुध्यान परिभ्रम्यतरं हसा भक्त्या निर्मदिदाशेष कषाय दिशुना अर्जुनः गीतं भगवता ज्ञातं यत्तत् सङ्क्राममुत्तनि कालघर्म तमोरत्तं पुनरत्यकमत् विभुः
यशोः ब्रह्म संपत्त्या संजन्नत्वेद संशयः येन प्रकृति नैपुण्यात् अलिङ्गत्वात् असम्भवः विसंज्ञ भगवन्मार्गम संस्थां यदुकुलस्य च स्वपदाय मदिं चक्रे निवृतात्माय युधिष्ठिरः प्रदाप्यानुसृत्य धनञ्जयोदितं नासं यदनं भगवद्गतिं च ताम् एकान्तभक्त्या भगवत्यदोक्षते निवेशितात्मा परराम संसदेः यया हरत् भवभारं तां दलं वजः वजः खण्डकं खण्डिकेनैव त्वयं चापि शिधुः समं यदा मत्स्यादिरूपणिः तत्ते जह्याति यदा नरः भवभारशविदो येन जहौ तश्च कलेवरम् यदा मुहुन्त भगवान् इमां महिम जहौ स्मदन् वा श्रवणीय सत्कथः तदा हरेव अप्रतिबुद्धचेतसाम् अधर्महेतुः कलिरन्वर्तते यदृष्टतत्परिसर्पणं बुधः पुरेश्च राष्ट्रस्य गृहे तदात्मनि विभाव्य लोभान्तरजिह्महिंसनात् अधर्मचक्रं गमनाय पर्यदत् विभाव्य लोभान्तरजिह्महिंसनात् अधर्मचक्रं गमनाय पर्यदत् स्वराट् पौत्रं प्रणयनम् आत्मनः सुसमं गुणैः दोय निव्या पदिं भूमेः अप्यषिञ्चत् प्रजाह्वये मधुरायं तदा वज्रं स्वरसेन पदिं ततः प्राजापत्यं निरूप्यष्टिम् अग्निन् अविभत् ईश्वरः सृज्य तत्र तत्सर्वं दुःखोलवलयादिकं निर्ममोऽहङ्कारः सञ्जन्य शेषपन्तनः वाचं जहापमनसि तत्प्राणयितरेच्छदं मृत्यावपानं सोत्सर्गं तं पञ्चत्वे ह्यजो हवित् त्रेत्वे उत्पादपञ्चत्वं तच्चैकत्वे हजिहोन्मुनिः सर्वम् आत्मन् अजुहवित् ब्रह्मण्यात्मानम् अव्यये चेरवासा निराहारो भक्तवांग मुक्तमुत्तजः दर्शयनात्मनः रूपं चडन्मत्त पिशाचवत् अनपेक्षमाणो नरकात् अशृण्वन् बधिरो यदा स्वदेशं प्रविवेशासां कदा पूर्वं महात्मभिः हृदि ब्रह्म परं ध्यायन् आवर्तेद यदो गतः सर्वे तमन निर्जग्मुः भ्रातरः कृतनिश्चयः हरिणा अधर्ममित्रेण दृष्ट्वा स्पृष्टः प्रजापतिः देहसाधिकृत सर्वार्थ ज्ञात्वा आत्यन्तिकमात्मनः मनसा धारयमासुः वैकुण्ठचरणाम्बुजं तद्ध्यानोत्तृप्तया भक्त्या विशुद्धदर्शना परे तस्मिन् नारायणपदे एकान्तमदयो गतिम् अभवद्रभावं ते आसद्भिर्विषयात्मभिः विदुध कल्माशस्थाने विरजेनात्मनैव हि यदुर विपरीत्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं ययो द्रौपदिशे तथा आख्याय पदिलाम् अणवेक्षतां वासुदेवे भगवती एकान्तमतिरावतं यशत्तयेदित् भगवत्प्रयाण पाण्डवसुतानां यदि सम्प्रयाणं शृणोत्यलं स्वस्थेनं पवित्रं लब्ध्वा हरो भक्तिमुपैति सिद्धिं श्रीहरे नमः शर्म शरणं नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द अथ षोडशोऽध्यायः सदुवाच तदा परीक्षित त्वजवर्य शिक्षया महिं महापाकवद शशासः यदा हि सूक्ष्मसुत्याम् अभिजातकोपितः समादिशन् विप्र महत्गुणस्तदा स उत्तरस्य तनयाम् उपयेम इरावतिम् जनमेजयादिं चतुरस्तास्याम् उत्पादयत् सुधान् आजहारास्मेदं स्त्रीन् गङ्गायां परिदक्षिणान् सारत्वतं कुरुं कृत्वा देव यत्राक्षिकोचरः निजग्राह ओजसा वीरः कलिं दिक्पचये क्वचित् नृपलिङ्गतरं सूत्रं क्लन्तं गोमिथिलं तथा शृणुवाच कस्य हेतु निजग्राह कलिं दिक्पचये नृपः हृदेव चक्ष्णदृक् उसुद्रव असौ गां यः पदा हनत् तत्कथ्यता महाभाग यदि कृष्ण कदाश्रयम् अधवास्य पदां भोजं मकरन्तलिहां सदां किमन्यरसतालाभे आयुषो यत् श्रुत्रायुषं नृणामङ्ग मर्त्याणां मृतमुच्यताम् इहोपहूत भगवान् मृत्युः सामित्रकर्मणि न कश्चन म्रियते तावत् यावदास्तैहान्तकः एतदर्थं हि भगवान् आहूतः परमर्षिभिः अहो नृलोके पर्येदः हरिलीलामृतं वचः मंदस्य मंदप्रज्ञस्य वयं मंदायुषश्च वै नेत्रय हरियते नक्तं दिवाच व्यक्तकर्मभिः सुदुवाच यदा परीक्षित कुरुजाङ्गले अशृणोत् कलिं प्रविष्टं निजचक्रवर्तिते यशंय वार्तम् अनधिप्रियां ततः सरासनं संयुग शौण्डिरादते स्वलङ्कृतं श्यामदुरङ्गयोजितं रथं मृगेन्द्रध्वज आश्रितपुरात् रथं मृगेन्द्रध्वजम् आश्रितपुरात् रुदरथास्पत्विपपत्तियुक्तया स्वदेशेनया दिग्विजयाय निर्गतः पात्रास्त्वं केतुमालं च भारतं चोत्तरान् कुरुन् किम्पुरुषादीनि वर्षाणि विजित्य जगृहे बलिं तत्र तत्र वसुन्बाणः स्वपूर्वेषां महात्मनां प्रहीयमाणं च यशः कृष्णमाहात्म्यसूचकम् आत्मानं च परित्रादम् अश्वत्थाम्ना अस्त्रतेजसा
असृजसः स्नेहं च विष्णुपात्राणां देशं भक्तिं च केशवे तेभ्य परमसन्तुष्टः प्रीतिर्जुम्बितलोचनः महादराणि वासंसि तदोद्धारण महामणः सारथ्य पार्षद सेवन सत् सख्यदौत्य वीरासन अनुगमनस्तवन प्रणामान्य स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णोर्भक्तिं करोति नृपतिश्चरणारविन्दे तस्य वर्तमानस्य पूर्वेषां मृत्युमन्वहं नादिदूरे कुलकिलाश्चर्यं यदासीत् तन्निबोध मे धर्मपदेहेन चरणविच्चायाम् उपलभ्यतगां प्रत्यति स्मार्शवतनां विभत्सामिव मातरं धर्मवाच कश्चित् भद्रे अनामयम् आत्मनस्ते विच्चायासि म्लाय देशन्मुखेन आलक्ष्ये भवतीम् अन्तरातिं दूरे गन्तुं शोचसि कश्चनाम्ब पादन्यूनं शोचसि मैकपादम् आत्मनं वा वृषणैर्भोक्ष्यमाणम् अहोसुरादीन् हृदयज्ञवाहन प्रजाबुध स्मिन् भगवत्यपश्यति आरक्षमाणः स्त्रिय ऊर्विबालान् शोचस्यदो पुरुषादिर्यवार्तान् वाचं देवीं ब्रह्मकुले कुकर्मणि अब्रह्मण्ये राजकुले कुलक्रियान् किं शत्रुबन्धु खलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि इतस्ततो वासनपानवास स्नानव्यवायोन्मुख जीवलोकं यत्माम्बुदे भूरि परापदार कृतापदारस्य हरे दरिद्रे अन्धशतश्च स्मरति विशिष्टकर्माणि निर्वाण विलम्बितानि इदं मम चक्ष्मदवादिमूलं वसुन्धरेयेन विकर्षितासि हालेन वादे बलिनं बलियसा सुराचितं किं हृदमम्ब सौभगं धरणिवाच भवान् हि देव तत्सर्वं यर्मां तन्मानु पृच्छसि चतुर्भिर्वर्तसे येन पादैर्लोकसुखावहैः सत्यं शौचं दया शान्तिः त्यागसन्तोष आर्जवं समोतमस्तव सौम्यं तिदिक्षोपरदिक्षुदम् श्रुतम ज्ञान विरक्तिरैश्वर्यं शौर्यं तेज बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिः स्थैर्यं मार्तव्यम् एव च स्थैर्यं कान्तिः धैर्यं मार्तव्यम् एव च प्राकल्प्यं प्रश्रयशीलं सह ओजो बलं भगः गाम्भीर्यं स्थैर्यम् आस्तिक्यं कीर्तिमान् अनहङ्कृतिः एते चान्यच्च भगवन् नित्या यत्र महागुणः प्रात्यमहत्वमिच्छद्भिः न वियन्ति स्म कर्गचित् तेन गुणपात्रेण श्रीनिवासेन सम्प्रतं शोचामि रहितं लोकं पापण खलिनेक्षितम् आत्मानं चाणुशोचामि भवन्तं चामरोत्तमं देवान् पितॄन् ऋषीन् साधून् सर्वं वर्णांस्तथा आश्रमान् ब्रह्मादयो बहुदितं यत्तपाङ्गमोक्ष कामस्तवः समचरन् भगवत्प्रपन्नः साक्षी स्ववासम् अरविन्दवनं विहाय यत्पादसौभगमलं भजते अनुरक्ता तस्याहम् अब्ज कुलिशाङ्कुशकेतुकेतैः श्रीमत्पदेर्भगवतः समलङ्कृताङ्गी त्रीणत्यरोच उपलभ्य तदोपि बुद्धिं लोहन् समां दर्शयत् उत्स्मयतिं ततन्ते यो वै ममादिपरम् आसुरवंशराज्ञाम् अक्षहिनी सदम् अवानुदत् आत्मतन्त्रः तां दुस्तमूनं पदमात्मनि पौरुषेण सम्पादयन् यदुषु रम्यम् अपिप्रदङ्गम् कावा सखेद विरहम पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितबल्कुजल्पैः स्थैर्यं समानं महरन् मधुमानि नीलं रोमोत्सवो मम यतं गृहे पिटङ्कितायाः तयोर्येवं कथयतुः पृथिवी धर्मयोस्ततः परीक्षन्नाम राजर्षि प्राप्तः प्राचीं सरस्वतीं श्रीहरे नमः शर्मिष्ठरे नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द आदसप्तदशोऽध्यायः सोदवाच तत्र गोमेदं राजा हन्यमाणमनाथवत् दण्डहस्तं च वृषलं तदृश नृपलाञ्छनं वृषं मृणालतबलं मह्यन्तमिव बिभ्यतं वेपमानं पदैकेन सीदन्तं सूत्रधारितं कां च धर्मदुःखां तेनं वृषं सूत्रपदाहतां विभत्सं शास्त्रपदनं क्षामं व्यवसमिच्छतिम् अप्रचतमारूढः खातस्परपरिच्छितं मेघगम्भीरया वाचा समारोपितकर्मकः हस्तमच्चरणे लोके बलात्यांश्च बलान् बलि नरदेवासि वेषणः नडवत्कर्मणात्मजः यस्त्वं कृष्णे कदे दूरं सह खण्डीवदन्वण शौच अस्य शौचान् रहसि प्रहरण वदमर्हसि त्वं वा मृणालधवलः पादन्यूनः पदाचरन् रसरूपेण किं कश्चित् देवनः परिकेदयन् न जातु पौरवेन्द्राणां दोदण्डपरिरम्भिते भूतले अनुपतन्त्यस्मिन् विनादे प्राणिनां शुचः मा सौरभेय अनुशुचो व्येदो दे वृषणात् भयम् मारोदिरम्ब भद्रं ते कलानां मयि शास्त्री यस्य राष्ट्रे प्रजा सर्वास्त्रस्यन्ते साध्य साधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्बहो गतिः एष रक्तं परो धर्मख्यातानाम् अर्थनिग्रहः आदिज्ञानं वदिष्यामि बोधद्रोहम् असत्तमम्
वावृश्चित् तव पादं स्त्रीन् सौरभेय सदुष्पद मा भुवस्त्वातृषा राष्ट्रे राज्ञं कृष्णानुवर्तिनाम् आख्याहि वृषं वृषभत्रं बह साधनम् अकृताकसाम् आत्मवैरप्यगर्तारं पार्थानं कीर्तिदूषणं जनो अनागस्त्यहं पुजञ्चन सर्वदा अस्यच्च मद्भयं साधनमत्रमेव स्यात् असाधुतमने कृते अनागस्त्यः भूतेषु य आगस्कृन्निरङ्कुशः आहर्तास्मि भुजं साक्षात् अमर्त्यास्मि साङ्गतम् अमर्त्यस्यापि साङ्गतं राक्तो हि परमो धर्मः स्वधर्मस्थाणुपालनं सा सुधन्यान् यदा शास्त्रम् अनापत्यो उत्पदानि धर्मवाच एतत् पाण्डवे ज्ञानम युक्तमार्ताभयं वचः येषां गुणगणैः कृष्णो दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि यतः स्युः पुरुषस्य पुरुषं तं निजानीम वाक्यभेदविमोहितः केचिद्विकल्पवसन आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावम् अपरे प्रभम् अप्रतज्ञात् अनित्य स्यात् इति केषु अपि निश्चयः अत्राणरूपं राजर्षि विमृशस्व मनीषया सुदुवाच एवं धर्मे प्रवदति स सम्राट् ध्वजसत्तम समाहितेन मनसा विगेतः पर्यषष्टतम् राजोवाच धर्मं प्रविशि धर्मज्ञ धर्मासि वृषरूपतृक् यत्र धर्म राजोवाच धर्मं प्रविशि धर्मज्ञ धर्मासि वृषरूपतृक् यद्धर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं बदिरगोचर चेद स्वपचश्चाभिः बोधानामिति निश्चयः तव शौचं दया सत्यमिति पातः कृते कृतः अधर्मं शस्त्रयो भग्नः स्मयसङ्गमतेस्तव इदानीं धर्मपादस्ते सत्यं निर्वर्तयत्यतः न जकृक्षद्य अधर्म अयम् आन्ध्रदेन इति तक्कलिः इयं च भूर्भगवदा तं जकृक्षद्य अधर्मो अयम् आन्ध्रदेन इति तः कलिः इयं च भूर्भगवदा न्यासितोरुपराक्सदि श्रीमद्भ्यस्य तत्पदन्यासः सर्वतः कृतकौतुक शोचतर्षुकला सात्वे दुर्भगो वोचितातुना अब्रह्मण्यान् नृपव्याजा सूत्रा भक्ष्यन्ति मामिति इति धर्मम् अहिंसैव सात्विकत्वा महारथः यशादमाददेकर्कम खलये अधर्महेतवे तं जिघंसम् अभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं सरसा समघातभयविह्वलः पतितं पादयोर्भिरः कृपया दीनवत्सलः सर्वजन अवधिश्लोक्य आह चेदं हसन्निव राजोवाच नदे कुडाकेश यशोधरणं पत्राञ्जलिर्वै भयमस्ति किञ्चित् न वर्तदैव्यं भवदा कदञ्चन क्षेत्रे मदीयत्वम् अधर्मबन्धुः तामर्तमाणं नरदेव देहेषु अनुप्रवृत्त अयम् अधर्मभोगः लोभान्धृतं चौर्यमणार्यमम्भो ज्येष्ठश्च माया कलहश्चिदम्बः न वर्तितव्यं तत् अधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मवर्ति यत्र यजन्ति यज्ञैः यज्ञेश्वरयज्ञविधानविज्ञाः यस्मिन् हरिर्भगवान् युज्यमाण युज्यामूर्तिर्यजतां शं तनोति कामणमोहणशरजङ्गमाणम् अन्तर्बहिर्वायुरिवैश्य सात्मा सुदुवाच परीक्षितेवम् आदिष्टः स कलिर्जातवे वधुः तमुत्यदासि माहेदं दण्डवाणीं विवत्यतम् हरिर्वाच यत्र क्वचनवत्स्यामिः सार्वभौम तवाक्यः लक्षयेत तत्राभिः त्वामात्येषु सरासनं तन्मे धर्मप्रदं श्रेष्ठस्थानं निर्देशमर्हसि यत्रैव यदो वत्स्य आदिष्टंस्ते अनुशासनं सुदुवाच अप्यतितस्तदा तस्मै स्थानानि कलये तदो द्योतं पाणस्त्रियस्वर्ण यत्र धर्मचतुर्विधः पुनश्च यचमाणाय जातरूपम् अदत्प्रभुः तदन्तृतं मदं कामं रजो वैरं च पञ्चमम् अमुनि पंचस्थानानि ह्यधर्म प्रभव कलिः औत्तरेयेण तत्तानि न्यवसत् तन्निदेशकृत् अधीतानि न से वेद बुभुष पुरुष क्वचित् विशेषदो धर्मशीलो राजालोहपतिर्गुरुः रसस्य नष्टं स्त्रीन् पादान् तपःशौचं दयामिति प्रतिसन्दत आस्वास्य महिं च समवर्तयत् स एष एतस्यत्यास्त आसनं पार्थिवोचितम् इदा महे नोपन्यस्तम् आज्ञारण्यं विवक्षितः आस्ते अधुनश्च राजर्षि गौरवेन्द्र श्रियोल्लसन् अजाह्वये महाभागश्चक्रवर्ती बृहच्छ्रवाः इत्थं बोधानुभाव अयम् अभिमन्युसुतो नृपः यस्य पालयेत क्षोणिं यूयं सत्राय दीक्षिताः श्रीहरे नमः शर्म नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अदाष्टादशोऽध्यायः सुदुवाच यो वै द्रोण्यास्त्र विपृष्टो न मातृतरे मृतः अनुग्रहात् भगवतः कृष्णस्य अद्भुतकर्मणः ब्रह्मकोपत्ति तत्यस्तुः तक्षकात् प्राणविप्लवात् न सम्मोहरुभयात् भगवत्यर्पिताशयः उत्सृज्य सर्वदा सङ्गम विज्ञादाजित संस्थितिः वैयासिके जहो शिष्या
शिष्यो गंगायां स्वं कलेवरं न उत्तम श्लोक वार्तानं जशतं तत्कथामृतं स्यात् संभ्रम अंतकाले अभिः स्मरदं तत्पदाम्बुजं तावत् कलेन्न प्रभवेत् प्रविष्ट अभिः सर्वतः यावदेशो मनुर्व्यः महानुर्व्याम् आभिमन्यव एकराट् यस्मिन् अहनि यस्येव भगवान् उत्ससर्जगाम् तदैव ह्य अनुवृत्त असौ आधर्म प्रभव कलिः नानत्वेष्टि कलिं सम्राट सारंग इव सारभुक् कुशलान्यासु सिद्ध्यन्ति नेत्राणि कृतानि यत् किं न बालेषु सूर्येण कलिना धीरभिरुण अप्रमत्त प्रमत्ते श्रियो नृषु वर्तते उपवर्णितव्यदत्वः पुण्यं पारीक्षितं जमया वासुदेव खदो वेदम् आख्यानं यत या कदा भगवतः कदनीयोर्कर्मणः गुणकर्माश्रयः पुंभिः संसेव्यास्ता बुभुषुभिः ऋषिवचो सोदजेव समा सम्य शाश्वतिर्विशदं यशः यस्तं संससि कृष्णस्य मर्त्याणाम् अमृतं हीनः कर्मन् यस्मिन् अनास्वासे धूमधूम्रात्मनां भवान् अपाय यदि गोविन्द पादपद्मासवं मधु तुलयाम लभे नाविन्न स्वर्गं न पुनर्भवम् भगवत संख्य संगस्य मर्त्यानं किमुदाशिषः को नाम तृप्यत्र रसवित् कदायं महत्तमैकान्त परायणस्य नान्तं गुणानाम् अगुणस्य जग्मुः योगेश्वर ये भववात्ममुख्याः तन्न भवन वही भगवत प्रधानो महत्तमैकान्त परायणस्य हरिरुदारं चरितं विशुद्धं शुश्रूषतं न विदनोद वित्पन्ने सवै महाभागवद परीक्षित येन भवत्काक्यम् अदप्रबुद्धिः नानन वैयासिक सप्तितेन वेजे ककेन्द्रत्वच पादमूलं तन्न परं पुण्यम् असंवृतात्तम् आख्यानम् अत्यद्भुत योगदिष्टम् आख्याहि अनन्ताचरितो बलवन्नं पारीक्षितं भागवताभिरामम् सुदवाच अहो वयं जन्म प्रदो अत्यहास्म वृत्तानुपत्यापि विलोम जाताः दौष्कुल्यमादिं यदनोदि शीघ्र महत्तमानम् अभिधान योगः कुतः गणतो नाम तस्यः महत्तमैकान्त परायणस्य यो आनंद शक्ति भगवान् अनन्तः महत्गुणत्वात् यम् अनन्तमाहो एतावदालु ननुसूचितेन गुणैरसाम्यान्न अधिशायनस्य हित्यतरान् प्राप्तयतो विभूतिः यशाङ्करेणं जुषते अणविप्सोः अदाविन् यत्पादनः सृष्टं जगत्विरिञ्चोपहृतार्हणाम्बः शेषं प्रणत्यन्यतमो मुकुन्तात् को नाम लोके भगवत्पदार्थः यत्र रक्तः सकसैव धीरा व्यवोह्य देहादिषु सङ्गमूढम् वर्जन्ति तत्पारमहंस्यम् अन्त्यं यस्मिन् अहिंसोपशमः स्वधर्मः अहं विपृष्टाद्यमनोः भवद्भिराचक्ष आत्मापगमो अत्र यावान् अवपदन्त्यात्मसमं पदत्रेणस्तथा समं विष्णुगतिं विपश्चितः एकदा तनुरुत्यम्य विचरन् मृगयां वने मृगाणानुगतः शान्तः श्रुतितस्त्रुषितो पुरुषं जलाशयम् अचक्षाणः प्रविवेश तमाश्रमं तदर्शमुनिमासीनं शान्तं मेळितलोचनं प्रतिरुत्येन्द्रियप्राणं मनोबुद्धिम् उपारतम् स्थानत्रयात् परं प्राप्तं ब्रह्मबोधम् अविक्रियं विप्रकीर्ण जडाचन्नं रौरवेण अजनेन च विशिष्यत् ताळुरुतगं तदा बोधमयाचत आळप्तत्र नभूं यादिः असम्प्राप्ता अर्क्यसून्ततः अवज्ञातम् इवात्मानमन्यमानश्चकोपः अबोधपूर्वः सकसः शुत्रभ्याम् अत्युतात्मनः ब्राह्मणं प्रत्यभूत् ब्रह्मणमत्सरमन्युरेव च सदु ब्रह्म ऋषेरंसे गदासुमुरकं जुषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् एष किं निपृता शेषकरणोन्मीलितक्षणः वृषा समाधिर आहोस्वित् किं नु स्यात् शत्रुबन्धुभिः तस्य पुत्र अतितेजस्वी विहरण बलगो अर्भुगैः राज्ञाकं प्रापितं तादं श्रुत्वा तत्रेदम् अब्रवीत् आहो अधर्मपालनं पेब्नं बलिम्बुजामिव स्वामिन्यकं यत् दासानम द्वारबाणं शृणामिव ब्राह्मणैः शत्रुपन्तुर्हित्वा रबालौ निरूपितः स कथं तत्गृहीत्वास्तः सभाण्डं भोक्तुमर्हति कृष्णे गदे भगवतिः शास्त्रव्युत्पादकामिनां तद्भिन्नस्येद नत्याहं सास्मि पश्यत मे बलम् एतत्परो शतां रक्षो वयसान् ऋषिबालकः कौशिक्यापि उपस्पृश्य वाक्वज्रं विससर्जः इदं लङ्घितमर्यादं दक्षकः सप्तमे अहनि दंक्षति स्म कुलाङ्गारं चोदितो मे तदद्रुहं ततो अप्यत्याश्रमं बालहो गले सर्पकले वरं पितरं वीक्ष्य दुःखार्थः मुक्तखण्डरुरुतः सवा आङ्गिरसो ब्रह्मणक्षत्वः सुतविलापनम् उन्मील्य शनैर्नेत्रे दृष्ट्वा स्वांसे मृदोरघं विसृज्य पुत्रं पप्रच्छ वत्स कस्मात् तिरोदिशि केन वादे अपकृतम् इत्युक्तः स न्यवेदयत् ऋषम्य शब्दमादतर्कमरो नरेन्द्रं स ब्राह्मणो नात्मजम् अप्यनन्दत् अहो पतांहो महदज्ञ जयकृतम् अल्पयसि द्रोह उरुद्धमो उत्तरतः
नवीन रवीन नरदेवन पराक्यम संवादमर्हस्य अभिपक्व बुद्धेः संवादमर्हसि अभिपक्व बुद्धेः यद्देजसा दुर्भिषकेन कुप्तः विन्तन्ति मत्राणि अहुदोपया प्रजाः अलक्ष्यमाणे नरदेव नाम्ने रथाङ्गपाणौ अयमङ्ग लोगः तदा हि चौर प्रचुरो विनक्ष्यत्य अलक्ष्यमाणो अभिवरूधवत् क्षणात् तदत्यन पापं विपैत्यनन् भयं यन्नष्टनादस्य वसूल् विलम्बकात् परस्मरन्ति सपन्ति पृच्छते पशुस्त्रियो अर्थनपुरतस्य वो जनः तदा आर्य धर्मश्च विलीयते नृणां वर्णाश्रमाचार यतस्त्रयीमयः वर्णाश्रमाचारयुतस्त्रयीमयः ततो अर्थकामापि निवेशितात्मनां शृणाम कपिनामिव वर्णसङ्करः धर्मपालो नरपतिः सदसम्राट् बृहत्सभाः साक्षात् महाभागवत राजर्षि हयमेदयट्टे श्रुत समयदो देनो नैवास्मात् चापमर्हति अभावेश स्वप्रत्ययेष बालेन अवक्वपुत्तिना पापं कृतं तद् भगवान् सर्वात्मा शन्तुमर्हति तिरस्कृता विप्रलुप्ताः शब्दा कृषिप्ता हदापि नास्ति तत्प्रतिकुल्पन्ते तद्भक्ताः प्रभुवापि यदि पुत्र कदाकेन स्वाणतप्तो महामुनिः स्वयं प्रकृतो राज्ञा नैवागं तत् अचिन्तयत् प्रायुष साधुवलोके परे त्वन्द्वेषयोजितः न विदन्ति न हृष्यन्ति यद आत्मा अगुणाश्रयः श्री हरे नमः शर्म शरण नमः गोपिका जीवनस्मरण गोविंद गोविंद अदि एकविंशत्यः सुदवाच महीवदिस्तद तत्कर्म गर्ह्यम विचिन्तयन् आत्मकृतम सुधर्मना अहो मया नीचमणार्य मत्कृतम निराकसि ब्रह्मणि कूढ तेजसि ध्रुवं ततो मे कृतदेव हेरणात् दुरत्ययं व्यसनं नातितिर्कात् तदस्तु कामं तव निष्कृताय मे यदा न कुर्यां पुनरेव मत्ता अत्यैव राजं बलमत्त कोशं प्रकोपित ब्रह्म कुलानलो मे तहत्पत्रस्य पुनर्न मे अभूत् पापी यसित्यत्वजतेव गोप्यः स चिन्तयन्नित्यमथा शृणोतु यदा मुने सुदोक्तो निरुदिस्तक्षकाख्यः ससाधुमेने नश्रेण दक्षकान् अलं प्रसक्तस्य विरक्तिकारणम् अदो विहाये ममुच्चलोकं विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्गसेवाम् अधिमन्यमाण उभाविशत्प्रायम् अमर्त्यनृत्याम् या वै लसत्श्री तुलसी विमिश्र कृष्णाङ्गुरेणु अप्यधिकाम्बुनेत्री पुनातिलोकान् उपयत्र शेषान् हस्तं न सेवेद मरिष्यमाणः यदि व्यवश्चित्य स पाण्डवेय प्रायोगपेशं प्रति विष्णुपत्यां तथ्यमुखन्ताङ्ग्रीपाणन्य भावो मुनिव्रत मुक्त समस्त संघः तत्रोपजग्मुर्भुवनं पुनाना महानुभाव मुनयस्य शिष्यः प्रायेण तत्तापि क्षमापदेशः स्वयं हि तीर्थानि पुनन्ति सन्तः अतिर्वसिष्ठ श्रवणः शरत्पाण अरिष्टनेमिर्भृगुरङ्गिराश्च पराशुरगादिसुधाद राम उद्यत्य इंद्र प्रमद इत्मबाहु मेधदिदेवल आष्टिशेनो भारतपजो गौतम पिप्पलादः मैत्री और्व खपश कुम्भयोनिः त्वयि वायुनो भगवन्नारदश्च अन्य च देवर्षि ब्रह्मर्षि वद्य राजर्षि वद्य अरुणादयश्च नाने ऋषिय प्रपरान्न समेदान अप्यच्च राजा सरसा भवन्ते सुगोपविष्टेष्वद देशभोजः कृत प्रणमः स्वचिकीर्षितं यत् विज्ञापयामास पवित्रचेत उपस्थितो अग्रे अविगृहीत पाणिः राजोवाच अहो वयं धन्यतमा नृपाणां महत्तम अनुग्रहणीयशीलाः राक्तां कुलं ब्राह्मणपादशौचात् दुरात्मसृष्टं पद गर्ह्यकर्म तस्य मे अगस्त्य परावरेषु यशक्तचित्तस्य गृहेष्वभीक्ष्णं निर्भेदमूलध्वजसावरूप यत्र प्रसक्तो भयमाशतत्ते तमोपयादं प्रतिगन्ति विप्र गङ्गा च देवी धृतचित्तमीशे त्वजोपसृष्टकुहस्तक्षको वा तत्फलं कायद विष्णुगादाः पुनश्च भूयात् भगवत्यनन्ते रतिप्रसङ्गस्य तदाश्रयेषु महोत्स्यां उभयामि सृष्टि मैत्रेस्तु सर्वत्र नमोत्विजेभ्यः पुनश्च भूयात् भगवत्यनन्ते रतिप्रसङ्गस्य तदाश्रयेषु महोत्स्यां उभयामि सृष्टि मैत्रेस्तु सर्वत्र नमोत्विजेभ्यः यदि स्म राजा अत्यवसायुक्तः प्राचीनमूलेषु कुशेषु तीरः उदङ्मुखो दक्षिणकूल अस्तेः समुद्रपत्न्यः स्वसुदन्यस्तभारः एवं च तस्मिन् नरदेव देवे प्रायुपविष्टे दिविदेव संगाः प्रसस्य भूमौ व्यकिरण्य प्रसूनैः मुदा मुहूर्तन्तु भयश्च नेतुः महर्षियो वै समुभा कथा ये प्रसस्य सात्वित्य अनुमोदमानाः ओच प्रजानुग्रहशीलसारा यदुत्तम श्लोक गुणाभिरूपम् नवा इदम राजर्षिवर्य चित्रं भवत्सु कृष्णं समनुव्रतेषु
ये अत्यासनं राजकिरीटजुष्टं सत्य जहुर्भगवत् पार्श्वकामाः सर्वे वयं तावत् इहास्महे अद्य कले वरव्यावदसौ विहाय लोकं परं रजस्कं विशोकं यास्यत्ययं भागवत प्रधानः आशुच्य तत्श्रीगणवच परीक्षित सममुदच्युत गुरु चाभ्यलीकम् आवर्षदैनान् अविनन्त्य युक्तान् सुसृष्टमाणचरितानि विष्णुः समागता सर्पति एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहादवामुत्रच्च कश्चनात् हृदय परानुग्रहम् आत्मशीलम् तदश्च वपृच्छ्यमिमं विपृच्छ्य हे प्रश्यप्य विप्र इति कृत्यतायाम् सर्वात्मना म्रियमाणश्च कृत्यं शुद्धं च तत्रामृत शुद्धं च तत्रामृषदाभियुक्तः तत्र भगवान् व्यासपुत्रो यदृच्छया गामणमाणानपेक्षः अलक्ष्यलिङ्गनिजलापदुष्टो वृतश्च बालिरवधूतवेषः तं तु यष्टवर्षं सुकुमारपादगौरवाक्वं स कपोलगात्रम् चार्वा यदाक्षोन् नसुतुल्यकर्ण सुब्रवाणनं कंबुसुजातगंडम निगूढ़जत्रं मृदुंगवक्षसम् आवर्तनाभि मलिवल्कूतरं च दिगंबरवक्त्रविकीर्णकेशं प्रलम्बबाहुं समरोत्तमाभं श्यामं सदाभिच्य वयोन् अंकलक्ष्म्यास्त्रीणां मनोक्तं ऋषिरस्मितेन प्रत्युत्थितास्ते मुनिः स्वासनेभ्यस्तल्लक्षणज्ञा अभिगूढवर्चसम् स विष्णुरादो आदितया आहताय तस्मै सपर्यां शिरसा आजहार तदनिवृत्तस्य बुधस्त्रयो अर्भगा महासने सोपविवेश पूजितः समृतस्तत्र महान् महीयसा ब्रह्मर्षि राजर्षि देवर्षि संगैः विरोचतालं भगवान् यतेन्तुः ग्रहक्षदारानिकरैः परितः प्रसन्तमासीनम् अकुण्ठमेधसं मुनिं प्रभबाहवदो अप्युपेत्य प्रणम्य मूर्त्ना वहितः कृताञ्जलिः नत्वा गिरा सुन्दरतया अन्वपृच्छत् परिषद्वाच अहो अद्य वयं ब्रह्मण सत्सेव्या शत्रुबन्धवः कृपया अदितिरूपेण भवद्भिस्तीर्थका कृतः येषां संस्मरणात् संस्मरणात् पुंसां सत्यशुद्ध्यन्ति वैग्रहः किं पुनः दर्शनस्पर्श पादशौच आसनादिभिः सान्निध्याद्य महायोगिन्य पादकानि महान्त्यभि सत्य नश्यन्ति वै पुंसां विष्णोरिव सुरेतरः अभिमे भगवान् प्रीतः कृष्णपाण्डुसुतप्रियः मैत्रुशसय्य प्रीत्यर्थं तद्गोत्रस्य आत्मबान्धवः अन्यदे अव्यक्तगतेः दर्शनं नः कथं नृणां यतरां म्रियमाणानां संसिद्धस्य वणयसः अधपृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्य यत्कार्यं म्रियमाणस्य सर्वदा यच्छोदव्यम् अधो जप्यं यत्कर्तव्यं च प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यत्वा विवर्ज्यं नूनं भगवतो ब्रह्मणो गृहेषु गृहमेदिनं न लक्ष्यते हि अवस्थानम् अभिगोदोहनं क्वचित् सुदुवाच एवम् आभाषितो पृष्टः स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बातरायणिः इति श्रीमद्भागवते महापुराणवैयासिकम् अष्टादशसहस्रं परमहंस्यां संहितायां प्रथमस्कन्धे सुखागमनं नाम एकोनविंशोऽध्यायः इति प्रथमस्कन्ध समाप्तः हरिः ओं तत्सत् श्री हरये नमः श्री हरे नमः शरण नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय मित्रोड ಮೊದಲ ಸರ್ಗಂ ಪೂರ್ತಿ ಮೊದಲ ಸ್ಕಂದಂ ಪೂರ್ತಿ ಆಡಿದೆ ராமாயணத்துல தான் சர்க்கம் வரும் இதுல அத்தியாயம் வரும் முதல் ஸ்கந்தம் பூர்த்தி அடையுது தடம் அடுத்தது ரெண்டாவது ஸ்கந்தம் பார்க்கணும் ராம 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 சீதாபதே ராம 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 राम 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 श्री राम नाम संकीर्तन की जय आंजनेय स्वामी की जय सर्व साधु मंडली की जय राम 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 श्रीमद् भागवत भगवान की जय राम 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 श्री हरे नमः श्री हरे नमः श्री हरे नमः सीतापति राम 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 श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम ओम तत्सत् இப்போ இரண்டாவது ஸ்கந்தம் முதல் அத்தியாயம் பாராயணம் பண்ணலாம் ओम तत्सत् ओम नमो भगवते वासुदेवाय श्रीमद् भागवत महापुराणं तृतीय स्कन्धः प्रथम अध्यायः ओम नमो भगवते वासुदेवाय श्री शुकवाच
वर्यान् यशते प्रश्नः कृतो लोकहितं नृप आत्मवित् सम्मत पुंसां शोधव्याधिशय परः शोधव्याधिने राजेन्द्र नृणां सन्ति सहस्रशः अवश्यताम् आत्मतत्त्वं गृहेषु गृहमेदिनां यत्र यः ह्रियते नक्तं व्यवायेन च वावयः दिवाच अत्तैः या राजन कुटुम्बभरणेन वा स्नेहापत्य कडत्रादिषु आत्मसैन्येषु आसत्स्वपि तेषां रमत्व निधनं पश्यन्नपि न पश्यति तस्मात् भारत सर्वात्मा भगवान् ईश्वरो हरिः शोधव्य कीर्तितव्यश्च स्मर्तव्यश्च इच्छतापयम् एतावन् सांख्यो हप्यं स्वधर्म परिनिष्ठया जन्म लाभ परपुंसम् अन्ते नारायण स्मृतिः प्रायण मुनयो राजन् निवृत्ता विदिशेदतः नैर्गुण्यस्ता रमन्ते स्म गुणान् कथने हरिः इदं बाहवदं नाम पुराणं ब्रह्म संहितम् अदितवान् पापराधु पितुर्द्वैवाणादहं परिष्कृतापि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेत राजर्षि आख्यानं यत् अधीतवान् तदहं ते अभिदास्यामि महापौरुषिको भवान् यस्य श्रद्धदामाशु स्यान्मुखन्ते मदिसदि एतन्निर्विद्यमानमिच्छतमहुदोभयं योगिनं नृपनिर्णीतं हरे नामानि कीर्तनं किं प्रमत्तस्य बहभिः परोक्षहायनैरिह परं मुहूर्तं विदितं गडेते शयसेतः खट्पङ्गनाम राजर्षि ज्ञात्मयात्तमिकायुषः मुहूर्त सर्वम् उत्सर्ज्य गतवान् अभयं हरिं तवाप्येत हि कौरव्य शब्दाहं जीवितावधिः अपकल्पये तत्सर्वं तावत् यत् साम्रायिकम् अन्तकाले तु पुरुष आहदे सत्पुरुषः चिन्त्यात् असङ्गशस्त्रेण स्पृहां देहे अणियेचितं गृहात् प्रवर्जितो देहः पुण्यतीर्थजलाप्लुतः सुच विविक्त आसेन विधिवत् कल्पितासने अप्यसेन् मनसा सुप्तं त्रिवृत्त ब्रह्माक्षरं परं मनो यच्चिदश्वासो ब्रह्मबीजम् अविस्मरन् नियचेत् विषयेभ्यो अक्षर मनसा बुद्धिसारथिः अनकर्मभिराक्षिप्तं सुपार्थे धारयद्धिया तत्रैक अवयवं ध्यायत् अभ्युच्छिन्नेन चेतसा मनोनिर्विषयं युक्त्वा तदकिञ्चन न स्मरेत् पदं तत्परमं विष्णुः मनो यत्र प्रसीदति अधस्तमप्यमाक्षिप्तं विमूढं मन आत्मनः यच्चधारणया दीर्घो हन्ति या तत्कृतं मूलम् यस्यां सन्धार्यमाणायाम योगिनो भक्तिलक्षणः आशु सम्पद्यते यो आश्रयं पत्रवीक्षतः राजोवाच यदा सन्तार्यते ब्रह्मण धारणा यत्र सम्मदा यादृशी वा हरे दासो पुरुषस्य मनोमलं श्रीशुगोवाच जितासनो जितस्वासो जितसङ्को जितेन्द्रियः स्थूले बहवदरूपे मनसन्धारयति या विशेषस्तस्य देहोऽयमस्तविष्टस्य स्तवीयसां यत्र दृश्यते विश्वं बोधं भव्यं भवश्च सत् आण्डकोशे शरीरस्मिन् शब्दावरणसंयुते वैराजपुरुषो यो असौ भगवन्धारणाश्रयः पादालमेतस्य हि पादमूलं पठन्ति तत्पाष्णि प्रभदे रसादलं महादलं विश्वसुजादगुल्पः तलातलं वैपुरुषस्य जङ्के ते जाननी सुदलं विश्वमूर्तेर्वरुद्वयं द्वेदलं चादलं च महीदलं तज्जघनं महीपदे नभस्थलं नाभिसरो गृह्णन्ति उरस्थलं ज्योतिरणिकमस्य ग्रीवामहर्वदनं वै जनोऽस्य तपोरराडिं विदराति पुंसः सद्यं तु शिष्याणि सहर्षशिष्णः इन्द्रादयो बाहव आहुरुषाः कर्णो दिश श्रोत्रममुष्य शब्दः नासत्यदर्शो परमस्य नासे प्राणास्य गन्तो मुखमग्निरिक्तः त्यो रक्षणे चक्षुर अबुत्पदङ्कः पक्ष्माणि विष्णुरहणि विवेच तद्भ्रो विजृम्भ परमेष्टिदिष्टिम् आवो अस्य दालु रस एव जिह्वा छन्दांश्चानन्दस्य शिरो गृह्णन्ति दंशा यम स्नेह कलात् जाने हासो जनन्माद गरिच्च माया दुरन्त सर्गो यत्तभाङ्गमोक्षः मृडोत्तरुष्टो अद्र एव लोभो धर्मस्तन आत्मपदो अस्य पृष्ठं कस्तस्य मित्रं विष्णु च मित्रौ अक्षय समुद्र गृह्यास्ति संगः नत्यास्य नाट्याद तनुरुहानि महीरुघा विश्वधनु नृपेन्द्र अनन्ते वीर्य स्वसितं मातरिस्पाद अनिर्भय कर्म गुण प्रवाहः यस्य केशान् विद्रम्भ वाहन वासस्तु सन्त्यं गुरुवर्य उद्भुम्नः अव्यक्तमाहुर हृदय मनस्थः चन्द्रमा सर्वविकारकोशः विज्ञान शक्ति महमामनन्ते सर्वात्मनन्दकरणं तिरित्रम् आस्वास्वदर्युष्टगजा नहानि सर्वे मृगा पशवश्रोणि देशे वयांसि तद्व्याहरणं विचित्रं मनुर्मनिष्य मणिजो निवासः कन्द्र विद्याधरचारण अप्सरस्वरस्मृतिरासुरानीकवीर्यः ब्रह्माननं सप्तभुज महात्मा विदुरङ्घ्रि
विडुरंग्रिष्ठित कृष्णवर्णः नानाविधाभिज्य गुणोपपन्नो द्रव्यात्मक कर्म विधान योगः यानासुवीस्वर विग्रहस्य यानासुवीस्वर विग्रहस्य य सन्निवेश कथितो मया ते सन्दार्यते अस्मिन् भविष्यत् स्तविष्टेः मनस्पबुद्ध्या न यदो अस्ति किंचित् योदो अस्ति किंचित् स सर्वदेवृत्यानुबोध सर्व आत्मा यदा स्वप्नदर्शनक्षितैकः तम सत्यमानन्तनिधिं भजेत् नान्यत्र सज्जति यदा आत्मपातः। इति श्रीमद्बाहुल्ये महापुराणे पारमहंस संहितायां तृतीये स्कन्धे महापुरुष संस्थानवर्णे प्रथमाध्यायः। श्री हरे नमः श्री हरे नमः श्री हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ तृतीयाध्यायः। श्री शुकोवाच एवं पुराधारणया आत्मयोनिः नष्टां स्मृतिं प्रत्यवरुत्य दुष्टात् तदा ससज्जेदम् अमोघदृष्टिर्यदाप्ययात् प्राक् व्यवसाय बुद्धिः साप्तस्य ब्रह्मण एष पन्था यन्ना विविर्या यदि धीरपत्तिः परिभ्रमस्तत्र न विन्दते अर्थान् मायामये वासनया शयाशयानः अध कविर्नामसु यावत्तः स्यात् अप्रमत्तो व्यवसाय बुद्धिः सिद्ध्यन्यतात्तेन यतेत तत्र परिश्रमं तत्र समीक्षमाणः सत्यं क्षितौ किं कशिवो प्रयासः बाहो स्पृशते शुभवर्खणे किं सत्यं जलो किं पुरदन्न पात्र्या दिक्पल्कलादौ सदि किं दुकोलैः क्षीराणि किंपदि नसन्ति दिशन्ति भिक्षां नैवां कृपा परिवृत सरिताप्यशुष्यन् वृत्तगुहा किम् अजित अवधिनोपसन्नानि कस्मात् भजन्ति कवयो तान् दुर्मदान्तान् एव स्वचित्ते स्वदयेव सिद्ध आत्मा प्रियो अर्थो भगवान् अनन्तः तम निर्वृदो नेदात्व भजेदः संसार हेतु परमश्च यत्र कस्तं थणत्रत्य पराणुचिन्तं हृदये पशुन् असदिं नाम युञ्च्यात् पश्यन् जलं परितं वैतरण्यं स्वगर्मजानं परितावाञ्चुषाणं केशे स्वदेहान्त हृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं सदुर्भुजं चतुर्भुजं कञ्चरदाङ्कशङ्ग गदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनाय दक्षिणं कदम्ब किञ्चल्कपशङ्गवाससं लसन् महारत्न हिरण्मयांगदं स्मरण महारत्न किरीट कुंडलम उन्नित्र हृत्पंकज कर्णिकालये योगेश्वर स्थापित पाद पल्लवम श्रीलक्ष्मणं कौस्तुभ रत्नकंतरम अम्लान लक्ष्म्या वनमाल याचितम विभूषित मेखल अंकुलीय महाधने नूपुर कंकनादिभिः स्निग्धामला कुंचित नीलकुंतले विरोचमानन हासभेषलम हदीन लीला हसितेक्षुणो लसत् भ्रूभंग संसूचित भूर्यनुग्रहम् इक्षेद चिंतामयमेनमेश्वरं यावन् मनोदारणे यावदिष्टते एकैकुशाङ्गानि दयानुभावयत् पादादि यावत् हसितं कदा प्रतः चितं स्थानम् अभोक्य धारयत् परं सुत्यदि दीर्घयदा यदा यावन्न जायते परावरेऽस्मिन् विश्वेश्वरे दृष्टिर्भक्तियोगः तावत् स्तवीये पुरुषस्य रूपं क्रियावसाने प्रयतस्मरेत् स्थिरं सुखं चासनमाश्रितो यदि हि यदा दिखासुरिममङ्गलोकं काले च देशे च मनो न सज्जयेत् प्राणान् नियच्छन् मनसा विजितासुः मनस्वबुद्ध्या अमरया नियम्य क्षेत्रक्रियेदं नयत् तमात्मने आत्मानम् आत्मनि अवरुत्य धीरो लप्तो शान्तिर्विलमेतो कृत्यात् न यत्र कालो अनिमिषां परप्रभो कुतो न तेव जगदं ययीशिरे न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् पदप्रदानं परं पदं वैष्णवामनन्ति तत् यन्नेदि नेदित्यदत् उत्सृक्षवः असृजतौराप्यम् अनन्य सौहृदा हृदोपगुह्यार्क पदं पदे पदे इत्थं मुनिस्तो परमेत् व्यवस्थितो विज्ञानतक्तिर्य सुरन्तिदाशयः स्वभाषणाभिद्यकुदं तदो अनिलम स्थानेषु षट्सुन्नवयच्चितक्रमः नाप्यं सदं श्रुत्यधिरोप्य तस्मात् उदानकत्योरसि तं नयन्मुनिः अदान संताय दिया मनस्वे स्वदान मूलभाषणगे नयेद तस्मात् ब्रुवर् अंतरम् उन्नयेद निरुत्त शब्दायतनो अनपेक्षः स्थित्वा मुहूर्तात्तम अहुण्ड दृष्टिः निर्वित्य मूर्तन विसृजत् परं गतः यदि प्रयासेन नृपः पारमेष्टं वैहायसानमुद यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छन् मनसेन्द्रियैश्च योगेश्वरणं गदिमाहुरन्तर् बहिस्त्रिलोक्या पवनान्तरात्मनां न कर्मव्यस्तं गदिमाप्नुवन्ति विद्यादवो योग समाधिवाचम् वैश्वानरं यादि विहाय स कतः सुषुम्नया ब्रह्मपदेन शोचिषा यदुद कल्काद हरिरुदस्तात् प्रयादि चक्रं नृपशैसुमारं तद्विश्वनाभिं तदिवत्य विष्णुः अनीयसा विरजेन आत्मनैकः नमस्कृतं ब्रह्मविदाम् उपैति कल्पायुष यत् विबुधा रमन्ते अदो अनन्तस्य महानलेन तन्दह्यमानं न निरीक्ष्य विश्वं निर्जातचित्तेश्वर जुष्टदृष्ट्यं यत् त्वैपरात्यं तदु पारमेष्ट्यं नेत्र सोगन जरान मृत्युः नार्तिर्न च उद्वेगैरुते कुतश्चित् यच्चित्तदाद रवयानिदं पितां तुरंत दुःख प्रभव अणुदर्शनात्
अदो विशेषं प्रतिपत्ति निर्भय स्तेनात्मनाभो अनलमूर्तिरत्वरन्ने ज्योतिर्मयो वायुमवेद्य कालः वायुवात्मना कम बृहदात्मलिंगम प्राणेन गन्धं रसनेन वैरसम रूपं तु दृष्ट्या स्वसनं तद्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाहुतिमुपैति योगी स बोधचक्षुरेन्द्रिय सन्निकर्षं मनोमयं देवमयं विकार्यं संसात्यगत्य सगतेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानम् उपैति शान्तम् आनन्तमयो अवसाने एदां गतिं बाहवतिं कदो यः स वै पुनर्नेह प्रसज्जते अङ्ग एदे श्रुतिते नृप वेदगीते त्वयापि पृष्टे ह सनातने च एवै पुरा रमणाः पृष्ठ आराधितो भगवान् वासुदेवः न ह्यतहन्य शिवपन्तः विशद संशदाभिः वासुदेवे भगवति भक्तियोः यतो भवेत् भगवान् ब्रह्म कात्स्यनेत्रीरन्वीक्ष्य मनीषया तदत्यवस्यत् गूढस्थो अतिरात्मन् यतो भवेत् भगवान् सर्वभूतेषु लक्ष्यते स्वात्मना हरिः दृश्य बुद्ध्यादिविर्द्रष्टा लक्षणैरनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा शोधव्य कीर्तितव्यश्च स्मर्तव्य भगवान् ऋणां पिबन्ति ये भगवदा आत्मनः सदामृतं श्रवण पुण्येश सम्प्रदं पुनन्ति ते विषय विदूषिताशयं व्रजन्ति तच्चरण सरोरहान्तिकं श्री हरे नमः शर्म शरण नमः गोविगार्जुनस्मृ गोविन्द गोविन्द अथ तृतीयाध्यायः श्रीशुवाच एवं वेद निगदितं पृष्ठवान् यद्भवान् मम ऋणं जन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चसु कामस्तु यचेत ब्रह्मणस्पतिम् इन्द्रियमिन्द्रिय कामस्तु प्रजाकाम प्रजापतिन् देवी मायां तृषि कामस्तेजस्कामो विभावसं वसुकामो वसुन्दत्रान् वीर्यकामो अतवीर्यवान् अन्नत्य कामस्तु अदितिमे स्वर्गकामो अदिते सुदान् यस्वान् देवान् राज्यकामः साध्यान् संसाधको पिशाम् आयुष्कामो अश्विनौ देवौ वृष्टिकामो इलां यजत् प्रतिष्ठकामो पुरुषो रोदसी लोकमातरो रूपापि कामो गन्धर्वान् श्रीकामो अप्सर उर्वशीम् आधिपत्य काम सर्वेषां व्यजेत परमेष्ठिनं यज्ञं व्यजते यशस्कामः कोशकाम प्रचेतसं विद्याकामस्तु गिरिशं ताम्बत्यार्थ उमांसतिं धर्मत्व उत्तमश्लोकं तन्तुं तन्मनु पितॄन् यजेत् रक्षाकाम पुण्यजनान् ओजस्काम मरुद्गणान् राज्यकाम मनुदेवान् निर्वृतिं तभिचरन् यजेत् कामकामो यजत् सोमम् अकामः पुरुषं परम् अकाम सर्वकामो वा मोक्षकाम उदारतिः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् अकामः सर्वकामो वा मोक्षकामो उदारतिः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् एतावनेव यजतामिह श्रेयसोदयः भगवत्यचलो भाव यत् भागवत संगतः ज्ञानं यदा प्रतिनिवृत्त गुणर्विचक्रम आत्मप्रसाद उदयत्र गुणेश्वसङ्गः कैवल्य सम्मत पदस्तद भक्तियोगः स्कोनिहृदो हरिकथासरतिं न कुर्यात् शृणुवाच इत्यभिव्याहृतं राजा निशम्य वरदर्शभ किमन्यत् पृष्ठवान् भूयः वैयासिकं ऋषिं कविम् एतशुश्रूषतां विद्वान् सोदनो अर्हसि विमर्शितं कदा हरिगदो तर्कः सतां स्युः सतसि ध्रुवं सभै भागवतो राजा पाण्डवे यो महर्तः बालक्रीडनकैः क्रीडन कृष्णक्रीडं यस्य आददे वैयासिकश्च भगवान् वासुदेव परायणः उर्गाय गुणोदारः सतां स्युर्हि समागमे आयुर्हृदि वैपुंसं उत्तीर्णस्तम च यन्नसो दस्यते यक्षणो निधः उत्तम श्लोकवार्तया तरव किं न जीवन्ति वस्त्र किं न स्वसन्त्युत न खादन्ति न मे हन्ति किं ग्रामो पशुवापरे स्वविट्टवराहोष्टगर्हि संस्कृत पुरुष पशु न यत्कर्णपदो पेतो जातु नाम कदा कृजः बलो बिले बदोर उरुक्रम विक्रमान् ये न शृण्वद कर्णपुडे नरस्य जिह्वा सदितात्रिके वसुद न च उभकायत् उरुकायकादाः बार परम पट्टगिरीट जुष्टम अप्युत्तमंगम नवेन मुखंतम सावो खरोन बोरुतो सपर्ज्याम हरे रसत्कांचन कंकणो उच्च कंगणो वा वर्खायिते नयने नरणं लिंकानि विष्णुना निरीक्षदो ये पादोण्डनं तौ त्रमजन्म पाजौ क्षेत्राणि नानुव्रजितो हरेज्यौ जीवश्चव बाहवदाङ्ग्रि रेणुं न जातु मत्या विलपेत उचस्तुः श्रीविष्णुपत्यमर्जस्तुलस्यः स्वसंशपो यस्तुन वेदगन्तं कलस्मसारं हृदयं वदेदं यद् गृह्यमाणिर्हरिनामधेयः न विक्रियेताद यदा विकारो नेत्रे जलं गात्रऋषेश हर्षः आदाव्य देह्यंग मनो अनुकूलम प्रभाषसे भागवत प्रतानः यदा वैयासिकरात्मविद्या विशारदो द्रौपदीं साधु पृष्टः श्री हरे नमः शर्म शर्म गोपिका जमस्मरण गोविंद गोविंद अथ चतुर्थाध्यायः सुतवाच वैयासिकरिति वशस्तत्व निश्चयमात्मनः उपदार्जमदिं कृष्णे औत्तरेय सतिं व्यदत् आत्मजाय सुधाकार पशुद्रविण बन्धुषु राज्ये चाविकले नित्यं विरुडाम अवदाजहो
अप्रचेम व्यवात्तम यन्मं पृच्छति सत्तमः कृष्णानुभाव श्रवणे सत्तदानु महामनः संस्था विज्ञाय संयस्य कर्म त्रैवर्तिकं च यत् वासुदेवे भगवयि या वासुदेवे भगवती आत्मभावं दृढं गतः राजोवाच समेचेन वशो ब्रह्मन् सर्वज्ञस्य दवाणक तमोभिशीर्यते मह्यम हरे कथयद कथं भूय वित्सामि भगवान् आत्ममायया यदिदं सजते विश्वं दुर्विभाव्यम् अधीश्वरैः यदा गोपा यदि विवर्यदा संयच्छते पुनः यां यां शक्तिमुपाश्रित्य पुरुषक्ति परपुमान् आत्मानं क्रीडयन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरिरद्भुतकर्मणः दुर्विभाव्यं विभावादि कविश्चापि चेष्टितं यदा गुणंस्तु प्रकृतेः युगवत् क्रमशः विभक्ति पुरुषस्तेकः कुर्वन् कर्माणि जन्मभिः विचिकित्सितम् एतन्मे ब्रवीत् भगवान् यदा शाब्दे ब्रह्मणि निष्णातः परस्मिंश्च भवान् खलु सुदुवाच चित्युपामन्त्रे राज्ञा गुणान् कथने हरिः ऋषिकेशम् अनुस्मृत्य प्रतिवक्तुं प्रचक्रमे शिशुगोवाच नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थान निरोधलीलया गृहीतशक्तित्रिदयाय देहिनाम् अन्तर्भवाय अनुबलक्ष्यवत्मने भूयो नमः सत्त्वजिनेच्छिदे असदम् असंभवाय अखिल सत्त्वमूर्तये पुंसां पारमहंस्य आश्रमे व्यवस्थितानाम् अनुमृख्य दासुषे नमो नमस्ते अस्तऋषभाय सत्पदां विदूरकाय काष्ठाय मोहकुयोगिनां निरस्त साम्यादि शयने राधसा स्वदामणि ब्रह्मणि रंस्यते नमः यत्कीर्तनं यत्स्मरणं यदीक्षणं यत्पन्दनं यत्श्रवणं यदर्शनं लोकस्य सत्यो विदनोति कल्मषं तस्मै सुपुत्र श्रवसे नमो नमः प्रजक्षणा यच्चरणोपसाधनात् संगम यतस्योपयदो अन्तरात्मनः विन्तन्ति हि ब्रह्मकथिं गदक्लमः तस्मै सुपुत्र श्रवसे नमो नमः तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रपितः सुमङ्गलः शैवं न विन्तन्ति विना यतर्पणं तस्मै सुपुत्र श्रवसे नमो नमः किरातहोणान्ध्र पुलिन्द पुल्कसा आवीर गंगा यवना कसातयः ये अन्ये च पापा यदुवाशयाशयः सुत्यन्ति तस्मै प्रभु विष्णवे नमः स एष आत्मा आत्मवदामधीश्वरस्त्रयीमयो धर्ममयस्तवोमयः कदब्जलिकर अजशंकरादिभिः वितर्कलिङ्गो भगवान् प्रसीदतां श्रियपति जज्ञपति प्रजापति दयापति लोकपतिर्धरापतिः पदिर्गदिश्चान्तकवृष्टिसात्पदां प्रसीदतां मे भगवान् सदां पतिः यदङ्घ्रि अविद्यान समाधितौ दयानु पश्यन्ति तत्त्वमात्मनः वदन्ति चेत् कवयो यदा रुचं समय मुकुन्द भगवान् प्रसीदतां प्रचोदिता येन पुरा सरस्वती वितन्वदाचस्य सदीं स्मृतिं हृदि स्वलक्षणा प्रादुरभूत् किल स्यदः समय ऋषीणां वृषभ प्रसीदतां बोधिर्महद्भिर्य इमा पुरो विभुर्निर्माय शेते यदमूषु पुरुषः भुङ्क्ते गुणान् षोडशात्मकः स्वालङ्कृशिष्ट भगवान् वचांसि मे नमस्तस्मै भगवते वासुदेवाय वेदसे प्रभुर्ज्ञानमयं संज्ञा यन्मुखाम्बुरहासवम् एतदेव आत्मभूराजन नारदाय विपृच्छ्यते वेदकल्प अप्यदत्त साक्षात् यदाह हरिरात्मनः श्री हरे नमः शर्म शरण नमः गोपिका जीवनस्मरण गोविंद गोविंद अधपञ्चमाध्यायः नारदवाच देव देव नमस्तेऽस्तु बोधभावनपूर्वक तत्त्वजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनं यत्र यत्तधिष्ठानं यतः सृष्टमिदं प्रभो यत्संस्थं यत्परं यश्च यत्तत्त्वं वद स तत्त्वतः सर्वं ह्येतद् भवान् वेद बोधव्य भवत् प्रभुः हरामलकवत् विश्वं विज्ञानावसितं तव यद्विज्ञानो यदाधारो यत्परस्तं यथात्मकः एकसदृशे बोधाने बोधिरेवात्ममायया आत्मन् भावयसेतानि न परा भावयन्न स्वयम् आत्मशक्तिम् अवष्टप्य वर्णाभिरिवाक्लमः नाहं वेद परं ह्यस्मिन्नापरं न समं विभो नाम रूप गुणैर्भाव्यं सदसत् किञ्चित् अन्यतः स भवान् आचरत् घोरं यत् तव सुसमाहितः तेन खेदयसि नस्तं पराशंकं प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर विजानीहि यदै वेदमहं बुद्धि अनुशासितः ब्रह्मोच सम्यक् कारणिकस्येदं वत्सते विचिकित्सितं यदहं चोदित सम्यः भगवद्वीर्य दर्शने नादन्तवतश्चापि यदा मां ब्रवीषिम्भोः अविज्ञाय परं मत्त एतावत्त्वं यतो हि मे येन स्वरोचिषा विस्मं रोचितं रोचयाम्यहं यदार्को अग्निर्यदा सोमो यदक्षग्रहधारकः तस्मै नमः भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुं विलज्जमानया यस्यास्तादमीक्षापदे अमया विमोहिता विहत्तन्ते ममाहमिति दुर्धियः द्रव्यं कर्मचकारश्च स्वभावजीव एव च वासुदेवात् परो ब्रह्मन् न चान्यो अर्थो अस्ति तत्त्वतः नारायण परा वेदा देवा नारायण गजः नारायण परा लोह नारायण परा मगः नारायण परो योग नारायण परं तपः नारायण परं ज्ञानं नारायण परा गतिः तस्यापि दृष्टिरे सस्य गूढस्थस्याखिलात्मनः सज्जं सृजामि सृष्टाहम् ऐक्षैव अभिशोधितः सत्त्वं रजस्तम इति निर्गुणस्य गुणत्रयः स्थितिसर्गनिरोधेषु गृहीतमायया विभुः
कार्यकारणकर्तृत्वे द्रव्यज्ञान क्रियाशयः वर्तन्ते नित्यतामुक्तं मायेन पुरुषं गुणः स एष भगवान् लिङ्गे स्त्रीभिर्येभिरधोक्षजः स्वलक्षित गतिर्ब्रह्मण सर्वेषमचेश्वरः कालं कर्म स्वपां च मायेश माय्यास्त्वया आत्मयथोच्छया प्राप्तं विभुभूषुरुपाददे कालात् गुणव्यधिकरः परिणामस्वभावतः कर्मणो जन्म महदपुरुषादिष्टात् अभूत् महदस्त विकृवाणत् रजसत्व ब्रह्मितात् रजसत्वोपब्रह्मितात् तम प्रधानस्तु अभवत् द्रव्यज्ञान क्रियात्मकः स्व अहंकार इति प्रोक्तः विकृवर्ण समाभूत्रितः वैकारिकस्तैजसश्च तामसश्चेति यद्विता द्रव्यशक्ति क्रियाशक्ति ज्ञानशक्तिरिति प्रभो तामसादपि बोधातिर्विकृवाणात् अमुन्नवः तस्य मात्रा गुणशब्दलिङ्गम यत् द्रष्टृदृश्ययोः अवस अद विकृवाणात् अभूत् स्पर्शगुणो अनिलः परान्वयात् शब्दवंश्च प्राणवोजसः बलं वायोरपि विकृवाणात् कालकर्म स्वभावतः उदपत्यते तेजो वै रूपवत् स्पर्श सप्तवत् तेजसस्तु विकृवाणात् आसितम्बो रसात्मकं रूपवत् स्पर्शवश्चाम्बो वशवश्च परान्वयात् विशेषस्तु विकृवाणात् अम्बसो गन्धवान् अभूत् परान्वयात् रसस्पर्श शब्दरूप गुणान्वितः वैकारिकान् मनोजज्ञे देव वैकारिकादशः दिक्पादार्क प्रचेदो अस्पि वक्ष्णीन्द्रोपेन्द्र मित्रकाः तैजसत्तु विकृवाणात् इन्द्रियाणि दशा भवन धारण शक्ति क्रिया शक्ति बुद्धिः प्राणश्च तेजसो श्रोत्रं त्वक् प्राणतृक् जिह्वा वाक् दुर्मेष्टा अङ्घ्रिपायवः यदेदे असङ्गता भावः बोधेन्द्रिय मनोगुणः यदा यदन निर्माणे न शेखर ब्रह्मवित्तम तदा संहत्य चान्योन्यम अभवत् शक्तिचोदितः सत्सत्त्वमुपादाय च वयं ससृज्यतः हर्षभोग सकर्षान्ते तदन्तमोदकेशयं कालगर्भ स्वभावस्तु जीव अजीवम् अजीवयत् स एव पुरुषस्तस्मात् अण्डम निर्वित्य निर्गतः सहस्रोर्वङ्घ्रि वाक्पक्षः सहस्रानन शिष्टवान् यस्याः अवयविर्लोकान् कल्पयन्ति मनीषिणः कार्यादिविरतः सप्त शब्दत्वं जलकार्यगणादिभिः पुरुषस्य मुखं ब्रह्मक्षत्रमेधस्य बाहवः ऊर्ध्ववैश्यो भगवतः पत्यं सूत्र अप्यजायते भूर्लोक कल्पितपत्यं भुवर्लोकायं भुवर्लोकस्य नाभितः हृदा स्वल्लोक आवरसः महर्लोक महात्मनः ग्रीवायं जललोकस्य दभोलोक स्तनत्वयात् मूर्तभिः सत्यलोकस्तु ब्रह्मलोक सनातनः तत्कर्त्यं चातलं कृत्तम् ऊरुप्यं विदलं विभुः जानिप्यं सुतलं शुद्धं जङ्गाप्यं तु तलातलं महातलं तु कुल्पाप्यं प्रपदाप्यं रसातलं पादालं पादतलत इति लोकमय पुमान् भूर्लोक कल्पितपत्यं भूर्लोक अस्य नाभितः स्वर्लोक कल्पितो मूर्त्ना इति वा लोककल्पना श्री हरे नमः शरण नमः गोविगा जीवनस्मरण गोविंद गोविंद अथ षष्ठोऽध्यायः ब्रह्मवच वाचां भक्ष्णिर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्य अमृतान्नानम जिह्वा सर्वरसस्य च सर्वस्वनं च वायुश्च तन्नासे परमायने अस्मिन्नर्वोषधीनां च घ्राणोः मोदप्रमोदयोः रूपाणां तेजसां चक्षुर्दिव सूर्यस्य चाक्षिणी कर्णोदिशं च तित्तनम श्रोत्रमाकर्ष सप्तयोः तत्कर्त्रं वस्तुसाराणम सौभगस्य च वाचनम त्वकस्य स्पर्शवायोश्च सर्वमेधस्य चैवहि रोमान् उद्भिज्य जादिनम यैर्वः यज्ञस्तु सम्प्रतः केशस्पर्शो दहान्यस्य शिलालोहप्रविद्युताम् बाहवलोकपालान् प्रायशः क्षेमकर्मणां विक्रमः भूर्भुवः स्वस्य क्षेमस्य शरणस्य च सर्वकाम वरस्यापि हरेश्चरण आस्पदम् अवां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसः कृष्ण उपस्तस्तु प्रजात्यानन्दनिर्वृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाय नृत्यनरयस्य गुदस्मृतः पराबोधिरधर्मस्य तमसश्चापि पश्चिमः नाट्यो नदनदीनां तु गोत्राणाम् अस्ति संहति अव्यक्त रस सिंधु नाम बोधानं निधनस्य च उदरं विदितं पुंसः हृदय मनसः पदम धर्मस्य ममदुप्यं च कुमाराण भवस्य च विज्ञानस्य च सत्वस्य परस्य आत्मा परायणम् अहं भवान् भवश्चैव ते इमे मणयो अकृचाः सुरासुरनरा नाखा खगाः मृग सरीसृपाः गन्धर्वाप्सरसो यक्षा रक्षो बोधगणोरगः पशुपे पितरसित्ता विद्याधरश्चारणात्रमः अन्य च विविधा जीव जलस्थल नभोगसः ग्रहक्षकेतवस्तारस्थलितः स्तनयत्नवः सर्वं पुरुष ये वेदं बोधं भव्यं भवश्च यत् तेनेदम् आवृतं विस्मं विदस्तिमति तिष्ठति
स्वदिष्टिं प्रतपन्न प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपस्तु तपत्यन्तर्बहिः पुमान् स्वामृतस्य अपयस्येषु मत्यमन्नं यदत्यकात् अहिमैष ततो ब्रह्मन् पुरुषस्य तरत्यः पादेषु सर्वभूतानि पुंसः स्थितिपदो विदुः अमृतं क्षेमम् अवयम् अंतिर्मुत्न त्रिमुत्न अदायुमुत्तसु पादस्त्रयो बहिश्चासन अप्रजानं य आश्रमाः अन्धस्य लोक्यास्त्वरो गृहमेदो अबृहत्प्रतः सदैव चक्रमे विश्वंग शासनानसने भुपे यत् अविद्या च विद्या च पुरुषस्तो वयाशयः यस्मादन्तं निर्विराट् चक्ति भूतेन्द्रिय गुणात्मकः तद्द्रव्यं तद्द्रव्यमत्यघात् विश्वमगोभिः सूर्य इवादवन्ने यदास्य नाप्यन् नलिनात् अहमासम महात्मनः नाविदं यज्ञसंभारान् पुरुषावयवातृदे देशयज्ञस्य पशवः स वनस्पतयस्कुशः इदं च देवयजनं कालश्चोरुगुणान्वितः वस्तुन्योषधय स्नेह रसलोह मृदो जलम रुचो यजंसि सामाणि चादुर्होत्रं च सत्तम नामधेयानि मन्त्रस्य दक्षिणाश्च व्रतानि च देवतानुक्रम कल्पः संकल्पस्तन्द्रमेव च कदयो मदय श्रद्धः प्रायश्चित्तं समर्पणम् पुरुषावयवैर्येते संभार संप्रदा मया इति संप्रद संभारः पुरुषावयवैरहं तमेव पुरुषं यज्ञं तेनैव आयुज्यम् ईश्वरं तदस्ते भ्रातरि मे प्रजानं पदयो नव आयजन्य व्यक्तम अव्यक्तम पुरुषम सुसमाहिताः ततश्च मनव कालहेचिरे ऋषियावरे पितरो विबुधा दैत्य मनुष्य कृतिभिर्विभूम नारायणे भगवति तदितं विश्वमाहितं गृहीतमायोर्गुणः सर्गादावगुणस्पदः सर्गादौ अगुणस्पदः स्वजामि तन्नियुक्तो अहं हरो हरति तत्पशः विश्वं पुरुषरूपेण परिपाति त्रिशक्तिदृक् इति ते अभिहितं दाद यदेदम् अनुपृच्छसि नान्यद् भगवतः किञ्चित् भाव्यं सतसतात्मकम् न भारति मे अङ्गवृषोपलक्ष्यते न वै क्वचिन् मे मनसो मृषा गतिः न मे ऋषिकाणि पदन्त्यसत्पदे यन्मे हृदत्कण्ड्यवदातृतो हरिः सोऽहं समं नायम् अयस्तवो मयः प्रजापतीनाम् अभिवन्तितपदिः आस्ताय योगं निपुणम समाहितस्तं नात्यगच्छम यदा आत्मसंभवः तदोऽस्म्यहं तच्चरणं समे येषां भवच्छेदं स्वस्तेन सुमङ्गलं यो ह्यात्ममाया विभवं स्मय पर्यघात् यदा नभस्त्वान्तमदा परे गुदः नाहं न यूयं यत्रतम गतिं वधुः न वामदेव किमुदा परे सुरः तन्माय्या मोहितबुद्धयस्थितं विनिर्मितं चात्मसमं विचक्ष्महे यस्य अवतारकर्माणि कायन्ति ह्यस्मदादयः अयं विदन्ति तत्पेन तस्मै भगवते नमः स एष अत्य पुरुष कल्पे कल्पे सृजत्यजः आत्मा आत्मनि आत्मना आत्मानं संयच्छति च ऋषित्वं केवलं ज्ञानं प्रत्यक् सम्यक् अवस्थितं सत्यं पूर्णम् अनात्यन्तं निर्गुणं नित्यमद्वयम् ऋषे विदन्ते मणयः प्रशान्तात्मेन्द्रियाशयाः यदा तदेवासु तर्कैस्तिरोदीयेते विप्लुतम् आद्यावतार पुरुष परस्य काल स्वभाव सत्सन्मनश्च द्रव्यं विकारो गुण इंद्रियाणि हि विराट स्वराट्यस्तात्मश्चरिष्णुपुम्नः अहं भवो यक्ति इमे प्रजेशा दक्षात ये भवदादयश्च स्वल्लोकबालः खगलोकबालः द्रुलोकबालः स्थललोकबालः गन्धर्व विद्याधराचारणेश ये यक्षरक्षोरग नागनाथाः एव ऋषीणां वृषभः पितॄणां दैत्येन्द्र सिद्धेश्वर दानवेन्द्राः अन्ये च ये प्रेत पिशाचभूत पुष्पाण्ड यादो मृग पक्षिदेशाः यत्किञ्च ग्रोहे भगवन् महस्वत् ओजसहस्वत् बलवत् श्रमावत् श्री ह्री विभूत्य आत्मवदद्बुधार्णं तत्त्वं परं रूपवदस्वरूपम् प्राधान्यतो यादृश आमनन्ति लीलावतारण पुरुषस्य पुंनः आवियतं कर्णकषाय शोषान् अनुक्रमिष्ये द इमान् सुपेशान् श्री हरे नमः शर्मः गोपिकार्जुनस्मरण गोविंद गोविंद அடுத்தது இந்த 7வது அத்தியாயத்துல 2வது ஸ்கந்தம் 7வது அத்தியாயத்துல பிரம்மதேவர் நாரதருக்கு பகவானுடைய அவதார கதைகளை சொல்றார். பார்க்கலாம். அது ஸ்ரீ ஹரே நம சர்ம நம கோபிகார்जुनस्मरण गोविंद गोविंद அது சப்தமோத்தியாயः ब्रह्मवाचम् यत्रोत्यतः श्रीधरोत्तरणाय विप्रत् गौडीं धर्म सकल यज्ञमयीमनन्तः अन्तर्महार्णव वभाकथमादित्यं तं दंशयात्रेमिव वच्रधरो ततार जातरुचेरजनयत् सुयमान् सुयज्ञ आहुतिर्सूनर् अमरानद दक्षिणायां लोकत्रयस्य महतिम् अहरत् यथार्थं स्वयं भुवेन मनना हरिरित्यनुक्तः यज्ञ च कर्तमगृहे त्वजविदेव होत्यं स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचे
जक्षेश कर्तव्य गृहे त्वजदेव हुत्यं स्त्रीभिः समं नवभिर् आत्मगतिं स्वमात्रे ओच यया आत्मसमलं गुणसङ्गभङ्गम् अस्मिन् विधूय कपिलस्य गतिं प्रवेदे अत्र अवत्यम् अभिकाङ्क्षत आहवृदुष्टो यद्दत्तो मयाहमिति यत् भगवान् स दत्तः यत्पादपङ्कज पराग पवित्र देहाद् योगत्तिमापुरु वयिं यद्हैहयात्यः तत्तं तव विविधलोक शिशुक्षयामि आदौ सनात सदपसः स चतुस्सनो अभूत् प्राकल्प संप्लव विनष्ट मिहात्मतत्वं सम्यक् जगादमणियो यतचक्षदात्मन्ने धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्याः नारायण नरेदिः स्मतव प्रभावः दुष्पा आत्मनः भगवतो नियमापलोभं देव्यस्त्वनङ्क प्रदना कडितं न शेकुः कामं दहन्ति हृदिनो ननु दोषदृष्ट्यः रोषं दहन्तमुत दे न दहन्त्य सह्यं सोऽयं यदन्तरमलं प्रविशत् बिभेदि काम कथं न पुनरस्य वनश्रयेद वेत्त सपत्नी उदितं प्रतिप्रान्तिराज्ञः बालो अभिः सन्नुपगतस्तपसे वनानि तस्मादत्य द्रवगतिमे गृणते प्रसन्नो दिव्यास्तवन्ति मणियो यदुपर्यतस्तात् तत्तेन उत्पद कथम तजवाक्यवज्र विप्लुष्ट पौरुष भगम निरये पतन्तं त्रात्पातिदो जगति पुत्रवतं च लेवे दुक्ता वसनि वसदा सकलानि येन नावेरसो वृषभ आसा सुदेवि सूणुर् यो वै चचार समदृक् जडयोगचर्यां यत्परमांशं ऋषयः पदमामनन्ति स्वस्थ प्रशान्तकरणः परिमुक्तसङ्कः सत्रे मम स भगवान् हयशीर्षादो साक्षात् स यज्ञपुरुषस्य तवनीयवर्णः छन्दोमयो मखमयो अखिल देवतात्मा वाचो बभूरु सदिः स्वसदो अस्य नस्तः मत्स्ययुगान्त समये मनुनो बलप्तः शोणिमयो निखिलजीवनिकायकेदः विप्संसितान्वुर्वये सरले महान्मे आदाय तत्र जहारहि वेदमार्गान् क्षीरोददौ अमरदानवयो दबाणम् उत्मत्नदाम् अमृतलप्तया आदिदेवः पृष्ठेन कच्छप बभुर्विततार गौत्रम् नेत्राक्षणो अत्रिपरिवर्त खशान कण्डूः त्रैविष्टभोरुभयः स नृसिंहरूपं कृत्वा भ्रमतु प्रगुलितं हराळवक्त्रं तैत्यन्तमाशु कदयापि पतन्तमारात् ऊरौ निपात्य विदतार नगैस्फुरन्तम् अन्धसरस्योरुबलेन पदे गृहीतुः ग्राहेण यूतपतिर् अम्बुजहस्तः आहितमादिपुरुषाखिलदोकनाथ तित्तशवश्रवणमङ्गलनामधेय श्रुत्वा हरिस्तम् अरुणार्तिनम् अप्रमेय चक्रायुध पदकराज भुजातिरूढः चक्रेण नक्रवदनम् विनिपात्य तस्मात् हस्ते प्रगृह्य भगवान् कृपयोज्जहार जायान् गुणैरपरज आप्यधिदेहे सुदानं लोकान् विचक्रम वैमानिक यददादि यज्ञः स्मां वामनेन च गृहे त्रिपदच्छलेन याञ्चामृते पदिचरण प्रभुर्न चाल्यः नातो बलिरयमुरुक्रम पादशौचम् आवर्षिका तृतवदो विपुदाधिपत्यम् यो वै प्रतिष्ठितमृतेन चिकित्सितन्यत् आत्मानमङ्गशिरसा हरे अभिमेने तोप्यं च नारद वृषं भगवान् विवृत्तं भावेन साधु परितुष्ट उवाच योगं ज्ञानं च बाहवतम् आत्मसतत्वदीपं यत्वासुदेव शरणा विदुरं च सैव चक्रं स दिक्ष्प विहितं दशसुस्पते जो मन्वन्तरेषु तन्मणुवं सतरो बिभर्ति दुष्टेषु राजसु तमं यदतात् स्वकीर्ति सत्ये त्रिवृष्ट वशतिं हृदयं चरित्रैः तन्वन्तरिश्च भगवान् स्वयमेव कीर्तिनाम्नां रुज आशुहन्ति यज्ञं च भागम् अमृतायुर् अवावरुन्त आयुश्च वेदम् अनुशास्त्यपदीर्य लोके शत्रं शयाय विद्नोपभृतं महात्मा ब्रह्म दुःख उचित पदम नरकार्तिलिप्सु उद्यन्त्यासौ अवनिकण्डकम् उग्रवीर्य त्रिसप्तकृत्य उरुतार परस्पतेन अस्मत् प्रसाद सुमुखः खड्गा कलेश एक्ष्पाकवंश अपदीर्य कुरोनिदेशे तिष्ठन्वनं सतयुतानुच आविवेश यस्मिन् विरुद्ध्य दशकन्धर आर्तिमार्च्छत् यस्मादात् उदधिरूढ भयाङ्गवेभो अस्मत् प्रसाद सुमुखः खड्गा कलेश एक्ष्पाकवंश अपदीर्य कुरोनिदेशे तिष्ठन्वनं सतयुतानुच आविवेश यस्मिन् विरुद्ध्य दशकन्धर आर्तिमार्च्छत् यस्मादात् उदधिरूढ भयाङ्गवेभो मार्गं सपत्य हरवत् विदधक्षोः दूरे सुहृन् मदिदरोष सुषोण दृष्ट्यां तादप्यमानमहरोरक नक्रचक्रः अक्षस्थलस्पर्शरुक्ष्णं महेन्द्रवाह तन्त्रिविडम्पित ककुब्जश ऊढहासं सत्यसुविहेसक विनेष्यति हा तारहर्तुर्विस्फुजितैर्तरुष उच्चरदो अधिसैन्ये
भूमेश्वरे धरभरूदगि विमत्तिदायाः क्लेशव्ययाय खलया सिद्धकृष्णकेशः जात करिष्यति जनान् उपलक्ष्य मार्गः हनुमानि चात्ममहिमोप निबन्धनानि दोघेन जीवहरणं यतुलिः काया त्रैमासिकस्य च पद शकडो अभवृत्तः यत्रिङ्गदान्तरगतेन दिवस्पृशोर्वा उन्मूलनम तिदरदार्जुनयोर्न भाव्यम यत् व्रजे व्रजपसन् यशदो य वेदान् पालंस्तजीव यत् अनुग्रह दृष्टिवृष्ट्या तच्चतये अधिवशवीर्य विलोलजिह्वम् उच्चाडयिष्यत्तोरघं विहरन् हृदिन्यां तत्कर्म दिव्यमिव यन्निश निश्चयानं दावाक्षिणा शुचिपने परिदह्यमाने पुण्यशतिर्व्रजमदः अवसितान्तकालं नेत्रे पिताय सबलो अनधिगम्य वीर्यः गृह्णीत यदुपवन्तम् अमुष्य मादा स्वल्पं सुतस्य नदु तत् तदमुष्यमादि यज्जम्बदो अस्य वदने बुबलानि ववि साम्यक्ष संकितमनः प्रतिबोधित आसीत् नन्दं च मोक्षति भयात् वर्णस्य पाशात् कोपान् विपिलेषु विहितान् मयसूनुना च अक्ष्ण्याप्रदं ऋषि शयनम् अधिश्रमेण लोकं विकुण्डम् उपनेष्यति गोकुलं स्म कोपैर्मखे प्रतिहदिहे वृजविप्लवाय देवे अभिवर्षति प्रसून कृपया रिरक्षुः तत् चलिन्द्रमिव सप्तदिनानि सप्तवर्षो मणकैककरे सलिलम् क्रीडन् बणे निशिनसागर रश्मिगौर्यां रासोन्मुखः खलबदायत मूर्छितेन उत्थिवित स्मररुचम रुजवृत्वधो नाम हर्तुर्हरिष्यति शिरोः धनदानुकस्य ये च प्रलम्ब खरदश तत्र केश्यरिष्ट मल्लेक कंस यवनः कुजपौण्ड्रगात्यः अन्य च साल्व कविवल्बल तन्दवक्त्र शब्दोक्ष शम्बर विदुरद ऋक्मिमुख्यः एवामृते समितिशालिन आत्तचापः काम्बोज मत्स्यगुरुकैकय्य सञ्जयात्यः यस्यन्त्यदर्शनं मलवार्तबीव व्याजाह्वयेन हरिणां निलयं तदीयम् हारणमेलदीयम् अवमृश्य द्रोणम स्वाहायुषमस्मनिगमो बददूरपारः आविर्हितस्तानीकं सहि तसत्यवद्यां वेदत्रमं विडपशो विभजिष्यति स्म देवत्यशां निगमवत्मनि निष्ठितानां भूर्भिर्मयेन विहिताभिरदृश्यदुर्भिः लोकं कदमं पदिविमोहम् आदिप्रलोभं वेषं विधाय बहुपाश्यतः औपधर्म्यम यर्कालये स्वपि सदां न हरे कथा स्युः पाखण्डिनो त्वजजना वृषला नद्रदेवाः स्वाहा स्वदा वषडिति स्म गिरो न यत्र शास्ता विविष्यते कलेर्भगवान् युगान्ते सर्गे तपो अहं ऋषयो नवये प्रजयशः स्थाने च धर्ममहम् धर्ममहमन्वमरावनीशाः धर्ममहं मनु अमरावनीशाः अन्ते त्वधर्म हरमन्यवसासुरात्यः माया विभूतये महापुरुषक्तिवाजः विष्णोर्न वीर्यकर्णाम कदमार्हदीह ये पार्थिवान् यवि कविर्विममे जसजांसि सस्कम्भयः हंसस्कलदा त्रिपुष्टं चस्कम्भयः स्वरं हसस्कलदा त्रिपुष्टम यस्मात् त्रिसाम्य सदनातुर्कम्भयाणम नान्तं विधां यहममि मणियो अकृजास्ते माया बलस्य पुरुषस्य कुतो अपरीये गायन् गुणान् दशसदारण आदिदेवः शेषो अधुनापि समवस्यति नास्य द्वारम् येषां स एव भगवान् दय्येत अनन्त सर्वात्मनाश्रितपदो यदि निर्व्यलेखं दे दुस्तरम् अधितरन्तिच्छ देवमायां नैव नैषां ममाहिमिति दे दुस्तरम् अधितरन्तिच्छ देवमायां नैषां ममाहिमिति दीहि स्वसृगालभक्ष्ये वेदाहमंग परमस्य हि योगमायां योजं भवश्च भगवानत दैत्यवर्यः पत्नी मनो सच मनुश्च तदात्मजाश्च प्राचीन वर्षिरुबुरंग उदद्रवश्च पत्नी मनो सच मनुश्च तदात्मजाश्च प्राचीन वर्षिरुबुरंग उदद्रवश्च इक्ष्वाकुरैलं मुचुकुंद विदेहकादि रघु अंबरीष सगरा गयनाहुषात्यः मांद्र तड़र्क सदन बनुरंदिदेवा
देवव्रतो बलिरामुत्तरयो दिलीपः सौभज्युतङ्क शिविते बल पिप्पलाद सारस्वतत्व पराशर भूरिषेणः यञ्ज विभीषण हनुमत् उपेन्द्र दत्त पार्थाष्टिशेन विदुरस्वत देवपर्यः देव वितन्त्य तिरन्त च देव माया श्रीसूत्र होन सबरा अभिपावजीवः यद्यत्पदक्रमपरायणशील शिक्षास्त्रिजग्जन अभिकिमुश्रुततारणाये सस्वप्रसन्तम् अभयं प्रतिबोधमात्रं सुत्तं समं सतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकपदान् क्रियार्थो माया परिधि अभिमुख्यच्च विलज्जमान तत्त्वे पदं भगवतस्य परमस्य भगवतः तत्त्वे पदं भगवतः परमस्य वंशो ब्रह्मेति यत् विदुरजस्र सुखं विशोकं सत्रियं नियम्य यदियो यमगत हेदिमे यज्ञो स्मराणिव निबाणगणित्रमिन्त्रः सश्रेयसमपि विवुर्भगवान् यतो अस्यः भावस्वभावविहितस्य सदप्रसिद्धिः देहे स्वदादिविकमे अनुविसर्ज्यमाने व्योमेव तत्र पुरुषो न विसर्ज्यते अजः सोऽयं दे अभिहितस्ताद् भगवान् विश्वभावनः समासेन हरेर्नान्यत् अन्यस्मात् सतश्चेत् इदं भागवत नाम यन्मे भगवतोदितम संग्रहो अयं विभूतीनां तमेतत् विपुलीकुरु यदा हरो भगवती नृणां भक्तिर्भविष्यति सर्वात्मनि अखिलाधारे इति संकल्प्य वर्णय आयां वर्णयतो अमुष्य ईश्वरस्य अनुमोदतः शृण्वतः सत्या नित्यं मायया आत्मा न मुह्यति। इति श्रीमद्भागवते महापुराणे पारमहंस्य संहितायां तृतीय स्कन्धे ब्रह्मणार्थ संवादे सप्तमोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अष्टमोऽध्यायः। राजोवाच ब्रह्मणा चोदितौ ब्रह्मण्य गुणाख्याने गुणस्य च यस्मै यदा प्राह नारदो देवदर्शनः एतद् वेदितुम् इच्छामि तत्त्वं वेद वेदाम्बर हरिरद्भुतवीर्यस्य कदा लोकसुमङ्गलः कथयस्व महाभाग यदाहम् अखिलात्मनि कृष्णे निवेश्य निस्सङ्गं मनस्त्यक्ष्य कलेवरं शृण्वद श्रुत्या नित्यं गृणतश्च अस्वचेष्टितं कालेन नादितिर्क्येन भगवान् विशते हृदि प्रविष्टकर्णतन्त्रेण स्वाणं भाव सरोरकं तुणदे समलं कृष्णः सरलस्य यदा सरत् दौदात्मपुरुष कृष्ण पादमूलं न वञ्चति मुक्त सर्वपरिक्लेशः पान्तस्वशरणं यदा यदतादुमदो ब्रह्मण देहारम्भ्यो अस्य धातुभिः यदृच्छया हेदनवः भवन्तमान् जानते यदा आसीत् यदुतरात् ब्रह्मम् आसीत् यदुतरात् पद्मं लोकसंस्थानलक्षणं यावानयं वै पुरुषः याता अवयवै पृथक् तावान् असो इति प्रोक्तः संस्था अवयवान्निव अजस्वदति बोधानि बोधात्मक यदनुग्रहात् तत्र शैकेन तत्र नामि पद्मसमुद्भवः स चापि यत्र पुरुषो विश्वस्थित्योद्भवाप्ययः मुक्त आत्माया मायेशः सेदे सर्वगुहाशयः पुरुष अवयवैर्लोकाः सपालपूर्वकल्पितः लोकैरमुष्यावयवः सपालरीतिसुश्रमः यावान् कल्पविकल्पो वा यदा कालो अनुमीयते बोधभव्यभवश्शब्दः आयुर्मानं च यत् सतः कालस्य अनुगतिर्जातु लक्ष्यदान्भिः बृहत्यपि यावत्य कर्म कथयो यादृशत्वरिसत्तम यस्मिन् कर्म समावायो यदा गृह्यते गुणानां गुणानां चैवः परिणामम् अभिप्सतम भूबाधालखगुप्योम ग्रहनक्षत्र भूप्रतम शरत् समुद्रते बाणम संभवश्चैदोगसाम प्रमाणम् अंडकोशस्य बाह्याप्यन्तर्भेदतः महदं चाणचरितं वर्णाश्रम विनिश्चयः युगानि युगमानं च धर्मोभयश्च युगे युगे अवताराणि चरितं यदाश्चर्यतमं हरेः गुणानां साधारणो धर्मः स विशेषश्च यादृशः श्रेणीनां राजऋषीणां च धर्मः कृत्यशजीवदां तात्पर्णं परिसंख्यानं लक्षणं हेतुलक्षणं पुरुषाराधन विधिर्योगस्य आध्यात्मिकस्य च योगेश्वरैश्वर्य गतिर् लिंगभंगस्तु योगिनाम वेदोपवेद धर्माणां इतिहास पुराणयोः। संप्लव सर्वबोधान विक्रम प्रतिसंक्रमः यष्टाबद्धस्य काम्यानां त्रिवर्गस्य च यो विधिः यश्च अनुसायिनां सर्गः पाखण्डस्य च संभवः आत्मनपन्थमोक्षौ च व्यवस्थानं स्वरूपतः यदा आत्मतन्त्र भगवान् विक्रीडत्य आत्ममायया विसृज्य वा यदा माया उदास्ते साक्षिवत्योः सर्वमेदश्च भगवन् पृच्छ्यते मे अणुर्वसः
तत्वतो अस्कस्य उदाहर्तुं प्रपन्नाय महामुने अत्र प्रमाण हि भवान् परमेष्टि यदा आत्मभूः परे च अनुतिष्ठन्ते पूर्वेषां पूर्वजैः कृतं न मे असव परायन्ते ब्रह्मन् अनशनादमे विविध अच्युत पीयूषम् अन्यत्र कुपिदात्वजात् सुतोवाच सौभमन्त्रराक्षा कदा यामिति सत्पतेः ब्रह्मराधो प्रसम्प्रीतो विष्णुराधेन संसदि प्राह भागवतं नाम पुराण ब्रह्म संहितं ब्रह्मणे भगवत् प्रोक्तं ब्रह्मकल्प उपाकते यत् परीक्षित ऋषभः पाण्डूनाम् अनुपृच्छति आनुपूर्व्येण तत्सर्वम् आख्यातम् उपचक्रमे श्री हरे नमः शर्म शरि नमः गोविगार्जुनस्मरणं गोविन्द गोविन्द अथ नवमोऽध्यायः श्रीशुकोवाच आत्ममायां हृदये राजन् बलस्य अनुभवात् पुनः न घटेत आत्मसम्पत्तः स्वप्नदृष्टुरिवादं च स बहुरूप इवापादि मायया बहुरूपया रममाणो कुले स्वस्य ममाहमिति मन्यते यहि वाव महिं निस्पे परस्मिन् कालमायोः रमेते कदसम्मोहस्त्यक्त्वोदास्ते तदो वयम् आत्मतत्त्वविषयत्यर्थं यदाह भगवान् ऋतं ब्रह्मणि दर्शयन् रूपम् अव्यलीक वृतात्रतः स आदिदेवो जगतां करोः कुरुः स्वदिष्टिमास्ताय सरुक्षैक्षत तानात्यगच्छत् त्रिशमत्र सम्मतां प्रपञ्च निर्माण विधिर्यगा भवेत् स चिन्तयन् त्वयक्षरम् स चिन्तयन् त्वयक्षरम् एकदाम्बस् उपाशृणोत् त्वैर्कथितं वचो विभुः स्पर्शेषु यत्षोडशम् एकविंशं निष्किञ्चनानां नृप यत् धनं विदुः यशमे तत्वक्तृतिदृक्षया दिशो विलोक्य तत्रान्यत् अवश्यमानः स्वदिष्टिमास्ताय विमृश्य तत्तिदं तपस्युपादिष्ट इवा तते मनः दिव्यं सकर्षाप्तम् अमोघ दर्शनो जितानिलात्मा विजितोपयेन्द्रियः आदप्य तस्माखिललोकतापणं तपस्तवीयं स्तपदं समाहितः तस्मै स्वलोकं भगवान् सपाजित सन्दर्शयामास परं न यत्परं निवेद संक्लेश विमोह सात्वसम स्वदृष्ट बुद्धिर्विबुधिरभिष्टुतम प्रपद्यते सत्वं च मिश्रं न च कालविक्रमः न यत्र माया किमुता परे हरेरनुव्रता यत्र सुरासुराच्युताः श्यामोपदातः सदपत्रलोचनः प्रसङ्गवस्त्रासुरश्च सुवेशः सर्वे चतुर्बाहव उन्मेषन्मणिर्प्रवेकनिष्कावरणः सुवर्चसः प्रबलवैद्युर्यमृणालवर्जसः परिस्फुरत्कुण्डलमौलिमारणः राजष्णुवीर्यः परितः विराजते लसत्प्यमानः बलिभिर्महात्मनां विद्योतमानः प्रमुदोत्तमात्युभिः स विद्युतः प्रबलिभिर्यदा नभः स विद्युत प्रबलिभिर्यदा नभः श्रीयत्र रूपिणी उरुकाय पादयोः हरोदिमानं बहुधा विभूतिभिः प्रेङ्गश्रिदाय कुसुमाखरा अनुकैर्विहीयमाना प्रियघर्म गायति तदर्श तत्रागिलसात्पदां पदिं श्रियपदिं यज्ञपदिं जगत्पदिं सुनन्तनन्तर प्रबलाहणादिभिः स्वपार्षदमुख्यैः परिसेवितं विभं प्रत्यप्रसादाभिमुखं तृकासमं प्रसन्नः सारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं चक्षुषि लक्षितं श्रिया अत्यर्हणीयासनम् आस्थितं परं रदं चतुष्षोडश पंचशक्तिभिः युक्तं बहिः स्वैरितरात्र छात्रभिः स्वयेव दामन रवमाणम् ईश्वरम् तत्तर्षणाह्लाद परिप्रदान्तरोः हृष्यतनु प्रेम पराशुलोचनः ननाम पादाम्बुजमस्य विश्वशक्ति यत् पारमहंस्येन पदादिगम्यते तं प्रीयमाणं समुपस्थितं तथा प्रजा विसर्ग निजशासनार्हणम् अवशेषतस्मितसोचिषा गिरा प्रियं प्रीतमना करस्पृशन् श्री भगवानुवाच तयाहं दोषितः सम्यक् वेदकल्पसरुक्षया चिरं हृदेन तपसा दुस्तोष कोडयोहिनां वरं वरय भद्रन्ते वरेशं माभिवाञ्छितं ब्रह्मन् शय्य परिश्रामः पुंसः मद्दर्शनावधिः मनीषिदानुभावायममः लोक अपलोकनं यत् वर्षत्तिरवस्य जगत्त परमं तपः प्रत्यादिष्टमया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षात् आत्माहं तपसो अनघ स्वजामि तपसैवेदं कृसामि तपसा पुनः बिभर्मि तपसा विश्वं विद्यं मे दुश्चरं तपः ब्रह्मोवाच भगवान् सर्वभूतानाम् अध्यक्षावस्थितो गृहाम वेदस्य प्रतिदत्तेन प्रख्यानेन चिकीर्षितं तदापि नादमानस्य नादनादाय त्वरावरे यदा रूपे जानीयन्ते तु अरूपिणः यदा आत्ममाया योगेन नानाशक्ति उपब्रह्मिदं विलुम्पन् विसृजन गृह्णन् विप्रत आत्मानमात्मना
क्रीडस्य अमोघसङ्कल्पः वर्णनाभिर्यदोर्नुते तदा तत्विषयं देहि मनीषां मयि माधवः भगवत्शिक्षितमहं करवाणि ह्यदन्ततः नेहमाण प्रजासर्कम्पत्ययं यदनुग्रहात् यावत् सगासक्यनिवेशते कृतः प्रजाभिसर्गे विभजामि भो जनम् अविक्लवस्ते परिकर्मणि स्थितः मामे समुन्नतमदो अजमानिनः श्रीभगवानुवाच ज्ञानं परमगुह्यं मे यत् विज्ञानसमन्वितं सरहस्यं तदगं च गृहाणकथितं मया यावानहं यदा भावो यत्र गुणकर्मकः तदेव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात् अहमेवासमेवाक्ले नान्यच्यत् सत् परम पश्चादहं यदेतश्च यो अवशिष्येत सो अस्म्यहम् तदेऽर्थं यत् प्रदीयेत न प्रदीयेत चात्मनि तद्विद्यातात्मनो मायां यदा आवास यदा तमः यदा महान्ति बोधानि बोधेशोच्चेष्वणुः प्रविष्टानि प्रविष्टानि तदा देशु न देशवहं एतावदेव जिज्ञासन तत्त्वजिज्ञासनात्मनः अन्वयव्यतिरेकाप्यं यत् स्यात् सर्वत्र सर्वदा एतन्मतं समादिष्ट परमेण समाधिना भवान् कल्पविकल्पेषु न विमुह्यति कर्हिचित् श्रीशुकोवाच सम्प्रदर्श्यैवम् अजनो चरणं परमेष्ठनम पश्यतस्तस्य तत् जरूपमात्मनो न्यरुणत् हरिः अनर्हितेन्द्रियात्ताय हरये विहिताञ्जलिः सर्वभूतमय विश्वं ससर्जेदं स पूर्ववत् प्रजापति धर्मपतिर्ये गदा नियमान् यमान् पत्रं प्रजानम् अन्विच्छन् आदिष्टत् स्वार्थकाम्यया तं नारद प्रियतमो रिक्तादानम् अनुव्रतः सशोषमाणशैलनः प्रश्यकेन तमेन च मायां विविदिशन् विष्णोर्मायेशस्य महामुनिः महाभागवतराजन पितरं पर्यदोषयत् दृष्टं निशाम्य पितरं लोहानं प्रपितामहं देवर्षि पर्वप्रच्छ भवान् यन्मान् पृच्छति तस्मा इमं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय बोधकृत् नारद प्राह मुनिः सरस्वत्यास्तले नृप जायते ब्रह्म परमं व्यासायामित तेजसे यदुदाहं त्वया पृष्टो वैराजात् पुरुषादितं यदा आसीत् तत्तुपाख्यास्ये प्रश्नान्यांश्च प्रश्नसः इति श्रीमद्भागवते महापुराणे संहितायां तृतीय स्कन्धे नवमो अध्यायः पतात् अध्यायத்தோட பூர்த்தி அடையுது இரண்டாவது ஸ்கந்தம் பாடிடலாம் அது தசம அத்தியாயः श्रीशुकोवाच अत्र सर्गो विसर्गश्च स्थाणुभूषणमोदयः मन्वन्तरे ईशानुकथा निरोधमुक्तिराश्रयः दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मनः सुदेनातेन चाञ्जसा बोधमातेन्द्रियधियां जन्म सर्ग उदाहृतः ब्रह्मणो गुणवैषम्यात् विसर्ग परुषस्मृतः सिद्धिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म बोधय कर्मवासनः अवताराणि चरितं हरश्चास्यानुवर्तिनां सदामेष गदा प्रोक्त नाना आख्यान उपब्रह्मिताः निरुदास्य अनुशयनम् आत्मनः सर्वशक्तिभिः मुक्तिर्हितः अन्यथा रूपं स्वरूपेण व्यवस्थितिः आवासश्च निरोधश्च यदश्चात्यवसीयते स आशय परं ब्रह्म परमात्मेति शब्दते यो आध्यात्मिकायं पुरुषसो असु एव अधिदैविकः यस्तत्रोवयविच्छेदः पुरुषो ह्यादिभौतिकः एकमेकतरा भावैक्यता नोपलवामहे त्रिदयं तत्र यो वेद स आत्मा असाश्रयाश्रयः पुरुषान्तन्विनिर्वृत्य यदासोंस विनिर्गतः आत्मनो अयनम् अन्विच्छन् अवो असाक्षित् शुचिः दास अवात्सित् सृष्टासु सहस्र परिवत्सरान् तेन नारायण नाम यदा बह पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावजेव एव च यदनुग्रहतः सन्ति न सन्ति यत्तुपेक्षया एको नानात्वम् अन्विच्छन् योगकल्पात् समुत्थितः बीजं हिरण्मयं देवमायया दशदत्त त्रिधा अधिदैवम् अदात्यात्मम् अधिभूतम् इति प्रभुः अधिदैवम् अदात्यात्मम् अधिभूतम् इति प्रभुः यदैकं पौरुषं बीजं त्रिधा विद्यते तच्छृणु अंधशरीर आकाशात् पुरुषस्य विशेषतः ओजसः बलं जज्ञे तद प्राणं महानुसुः अणुप्राणन्ति यं प्राणः प्राणन्तं सर्वजन्तुषु अवानन्ति नरदेवमिवाणुगाः प्राणनिर्षिपदा श्रुत् त्रिडन्तरालय जायते प्रभोः विवासुतो जक्षतश्च प्राङ्मुखं निरभिद्यते मगधस्थाणु निर्भिन्नं जिह्वः तत्रोपजायते
अतो नाना रसो जख्ने जख्वयः यो अधिगम्यते विवेक्ष मुखदो पुम्नो अक्षनिर्वाक्ये व्याहृतं तयोः जले वहितस्य सुजलम निरोधः समुजायते नासिके निरपित्येतं दोधु यदि नवस्पति तत्र वायुर्गन्धवहो ग्राणरसि दिक्षुक्षतः यदा आत्मनि निरालोकम् आत्मनं च तत्रक्षतः निर्भिन्ने क्षणे तस्य ज्योतिश्चक्षुर्गुणग्रहः वर्त्यमानस्य ऋषिभिर् आत्मनस्तत् जिकुक्षतः कर्णो च निर्वित्येतां दिशश्रोत्रम् गुणग्रहः वस्तुन मृदुकाठिन्ये लघुगुरुवोष्ण शीततां जिकृतस्तंग जिकृक्षतस्तंगं निर्पन्नः तस्यां सममहिरुहः तत्र च अन्तर्बहिर्वादस्त्वचा लब्धगुणवतः अस्तहुरुहतस्तस्य नानागर्भचिकीर्षयः तयस्तु बलवेन्द्रश्च आदानम् उभयाश्रयं पदं जिकीर्षतः पादहुरुहादे अभिकामिकां पद्यं यज्ञं स्वयं हव्यं कर्मभिः क्रियते नृभिः निरवत्यद शिष्णौद्वै अजानन्दामृतात्तिनः अवस्थासितकामानः प्रियं तत्तु पर्याश्रयं वसशुक्षोर धातुमलं निर्वित्यद वै गोतम ततः वायुस्ततो मित्रः उत्सर्ग अवयाशयः आशिशुप्सो पुरपर्यः नाभिद्वारमपाणतः तत्राबाणस्ततो मृत्युं पृथक्त्वम् अवयाश्रयम् आदित्सर अन्नबाणानाम् आसन् कुक्ष्यन्त्रनाट्यः नाडयः कुक्ष्यन्त्रनाडयः नत्यसमुद्रस्य दयस्तुष्टिपुष्टिस्तदाश्रये यदित्यासुर आत्ममायां हृदिकं निरपित्यत ततः मनस्ततश्चन्द्रः सङ्कल्पकाम एव च त्वक्चर्ममांसरुधिर मेधो मज्जास्तितादवः भूमि अप्पु तेजो मया सप्तप्राणव्यामाम्बुवायुभिः गुणात्मकान् इन्द्रियाणि हि बोधाति प्रभवा गुणः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद् भगवद्रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्च आवरणिर् अष्टभिर्बहिरावृतम् आदौ परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमत्य निर्णम नित्यम वाङ्मनस परम अमुनिः भगवद्रूपे मया ते अनुवर्णिते उभे अभिन कृष्णन्ते माया सृष्टि विपर्चितः स वाच्य वाचकतया भगवान ब्रह्मरूपतृक् नाम रूप क्रिया तत्ते सर्व सकर्म अकर्मकपरः प्रजापतिन् मनुन् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारण गन्धर्वान् विद्याधर असुरगुह्यकान् किन्नर अप्सरसो ग्राहान् सर्पान् किंपुरुषोरकान् मातृरक्ष पिशाचांश प्रेतभूत विनायकान् कुष्माण्ड उन्माद वेदालान् व्याधतान् ग्रहान् भी अकान् मृगान् पशून् वृक्षान् गिरीन् नृप सर्वशुभान् त्रिविधाश्चतुर्विधा जय जलस्थल नभोघोषः कुशला वृषः कर्मणां कथयस्तिमाः सत्त्वं रजस्तमेति दृश्यः सुरनृ नारकाः तत्र एकैकशो राजन् भिद्यन्ते कथयस्त्रिता यदैकैकतरो अन्याप्यां स्वभाव उपहन्यते स एवेदं जगत्तादा भगवान् सर्वरूपतृक् पुष्णादि स्थापयन् दिर्यं नरसुरात्मभिः तदा कालग्निरुत्रात्मः सत्सृष्टमिदमात्मनः सन्निगच्छति कालेन कणालीकं विवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नेत्थं भावेन हि परमं द्रष्टुमर्हन्ति सूरयः नास्ति कर्मणि तज्जन्मादौ परस्य अनुविधीयते तत्र प्रतिषेधार्थं माया आरोपितं हि तत् अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः यदि साधारणो यत्र सर्ग प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहं यथा पुरस्तात् व्याख्यास्ये पात्मं कल्पमदो शृणुवाच यदा हनो भवान् सोद शतबाहुदत्तमः चचारतीर्थानि भुवस्त्यक्त्वा वन्तुं सुतश्चजान् कुत्र कौशलव्यस्तस्य संवादो अत्यात्मसंश्रितः यत्वा स भगवस्तस्मै पृष्ठस्तत्त्वमुवाचः ब्रूहि नस्ततितं सौम्य विद्रस्य विचेष्टितं बन्धुत्यागनिमित्तं च तदेवागतवान् पुनः सुदुवाच राज्ञा परीक्षितः पृष्टो यदवोचन् महामुनिः तत्त्व अविदास्ये शृणुत राज्ञा प्रश्नानुसागर सुदुवाच राज्ञा परीक्षितः पृष्टो यदवोचन् महामुनिः तत्त्व अविदास्ये शृणुत राज्ञः प्रश्न अनुसारतः सुदुवाच राज्ञा परीक्षितः पृष्टो यदवोचन् महामुनिः तत्त्व अविदास्य शृणुत राज्ञः प्रश्न अनुसारतः
ಇದು ಶ್ರೀಮದ್ ಬಾಹುದೇ ಮಹಾಪುಣ್ಯ ವೈಯಾಸಿಕ ಅಷ್ಟಾದಶ ಸಹಸ್ರ ಪರಮಂಶಂ ಸಂಹಿತಾಯಾಂ तृतीय स्कंदे पुरुष संस्थान वर्णम नाम दशमोध्याय तृतीय स्कंद समाप्त हरि ओम तत्सत् श्री हरे नमः शर्म शरणम गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय सकल साधु मंडली की जय इतने रंडा स्कंद पूर्ति आड़े सीतापदे राम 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 श्री राम नाम संकीर्तन की जय आंजनेय स्वामी की जय श्रीमद् भागवत भगवान की जय राम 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 राम